अथो श्रीमद्भागवत जी महापुराणे परमहंस संहितायां वैयासिक्यां द्वादश स्कंदे प्रथमोऽध्याय प्रारंभ। श्री सुक उवाच जो अंतः पुरंजयो नामो भविष्यो बारहदरथो तस्यामात्तस्तु शूनको हत्वा स्वामिनम् आत्मजं प्रत्तो प्रद्दो प्रद्योत संज्ञम प्रद्योत संज्ञम राजानं कर्ता यत्पालको सुतः विशाखो उपोस्तत्पुत्रो भविता राजकोस्ततः नन्दीवर्धनः स्तत्पुत्रः पञ्चो प्रद्योतना इमे अष्टोत्रिंशोत्तरोशतं भक्षन्ति पृथिवीं नृपः शिशुनागस्ततो भाव्यो काको वर्णस्तु तत्सुतः क्षेमधर्मात्तस्य सुतः क्षेत्रज्ञः क्षेमधर्मजः विधिसारः सुतस्तस्यायातशत्रुर्भविष्यति दर्भकस्तत्सुतो भावि दर्भकस्याजायो श्रितः नन्दीवर्धनो आजेयो महानन्दिः सुतस्ततः शिशुनागा दशैवैते यष्टोत्तरशतोत्रयं समाभक्षन्ति पृथिवीं कुरुश्रेष्ठो कलो नृपः महानन्दिसुतो राजन् शूद्रागर्भोद्भवो बलि महापद्मपतिः कश्चित् नन्दो क्षत्रो विनाशकृत् ततो नेपा भविष्यन्ति शूद्रो प्रायः स्तु अधर्मिकः स एको क्षत्रां पृथिवीम् अनुलुङ्घितशासनः शशिष्यति महापद्मो द्वितीय इव भार्गवः तस्योचाष्टौ भविष्यन्ति सुमाली प्रमुखः सुतः य इमां भक्षन्ति महिं राजनश्च शतं समः नवो नन्द्यानुदिजः कश्चित् प्रपन्यानुद्धरिष्यति तेषाम् अभावे जगतिं मौर्या भक्षन्ति वै कलौ स एव चन्द्रगुप्तं स एव चन्द्रगुप्तं वै द्विजो राज्ये अभिषेक्षति तत्सूतो वारिशारन्तु ततश्चाशोकवर्धनः सुयसा भविता तस्यो संगतः सुयसः श्रुतः शालीशोकस्ततस्तस्यो सोमो शर्मा भविष्यति सतो धन्वा ततस्तस्यो भविता तद्बृहद्रथः मौर्या हि एते दशो नृपः सप्तत्रिंशच्छतोत्तरं समाभक्षन्ति पृथिवीं कलौ कुरुकुलद्वः अग्निमित्रो ततः तस्मात् सुज्येष्ठो भविता ततः वसुमित्रो भद्रकस्य पुलिन्दो भविता सुतः ततो घोषः सुतस्तस्मात् वज्रो मित्रो भविष्यति ततो भगवतस्तस्मात् देवो भूतिः कुरुद्वः शृङ्गा शृङ्गा दशैते भक्षन्ति भूमिं वर्षो शताधिकं ततः कन्यानीयं ततो कन्वानीयं भूमिर्जास्वती अल्पगुणान् निपु शृङ्गं हत्वा देवभूतिं क्वन्नो अमात्तस्तु कामिनं स्वयं करिष्यति राज्यं वसुदेव महामतिः तस्य पुत्रस्तु भूरित्रोस्तस्य नारायणः सुतः कन्यायना इमे भूमिं चत्वारिंशच्च पञ्च च शतानि त्रीणि भक्षन्ति वर्षाणाञ्च कलौ युगे हत्वा क्वान्यं सुशर्माणां तद्भृत्तो वृषलो बलि गां
भक्षति अंध्रो जातीयः कंचित कालमसत्तम कृष्णो कृष्णो नम अथो तद्भ्राता भविता पृथ्वीपति श्री शांतो कर्णस्तत्पुत्र हो पौन्नो माशस्तु तत्सुतः लंबोदरस्तु तत्पुत्र तस्माच्चि बिलको नृप मेघोस्वातिश्चि मेघोस्वातिश्चि बिलोकाद अटोमानस्तुत शतत अनिष्टो कर्मा हालिया हालिया स्तलोकस्तसो जात्मजः अनिष्टो कर्मा हालिया स्तलोकस्तसो जात्मजः पुरीशो भीरुस्तत पुत्रस्ततो राजा सुनंदनः चकार बहवो यत्रो शिवस्वातिररिन्दमः तस्यापि तस्यापि गोमती पुत्रो पुरीमानो भविता ततो मेदो शिरा शिवस्कंधो यज्ञो श्रीस्तत्सुतस्ततो जयो स्तत्सुतो भावश्चंद्रो विज्ञः सलोमधि एते त्रिंशत् नृपतयोश्चत्यार्यो अब्दो शतानि च षठो पंचाशच्च पृथिवीं भक्षन्ति कुरु नंदनो सप्ताभिरा अवभृता दशो गर्धोभीन निपः कंका षोडशो भूपाला भविष्यन्ति अतिलोलुपः ततो अष्टौ जवना भव्याश्चातुर्दशो तुरस्ककः भूयो दशो गुरु डांस्यो भूयो दशो गुरु डांस्यो मौला एकादशैव तु एते भक्षन्ति पृथिवीं दशो वर्षशतानि च नवाधिकाञ्च नवतिं मौला एकादशो क्षितिं भक्षन्ति अब्दो शतानि अंगो त्रीणि त्वयि संस्थिते ततः किलिकिलायां निपतयो भूतनन्दो अथो बंगीडि शिशु नन्दिश्च तद्भ्राता जशो नन्दी प्रवीरकः इति एते वै वर्षशतं भविष्यन्ति अधिकानि षट् तेषां त्रयोदशो सूता भवितारश्च बाल्यकः पुष्पो मित्रो अथो राजन्यो दुर्मित्रो अशो तथैव च एको काला इमे भूपः सप्तान्ध्रा सप्तो कोशलः विदूरपतयो भाव्या निषोधास्ततो एव हि मागधानास्तु भविता विश्वस्फुर्जि पुरञ्जयुः करिष्यति अपरो वर्णान् पुलिन्दो यदुमद्रकान् प्रजाश्चा ब्रह्म भूयिष्ठा स्थापयिष्यति दुर्मतिः बीर्जवान् खत्रम् उत्साद्दो पद्मो बत्याम् स वै पुरी अनु गङ्ग्याम् माप्रयागम् गुप्तां भक्षति मेदिनीं सौराष्ट्रो बन्त्याभिराश्चो शूरा अर्बुदमालवः व्रात्या द्विजा भविष्यन्ति शूद्रपाया जनाधिपः सिन्धोस्तटं चन्द्रभागां क्रौन्तीं काश्मीरमण्डलं भक्षन्ति शूद्रा ब्रात्तद्दां लेच्छाश्च ब्रह्मवर्चसः तुल्लोकाला इमे राजन् म्लेच्छो प्रायश्चो भूभृतः ते अधर्मान्वितोपरा
फल्गुदास्ति ब्रह्मण्यवः स्त्री बालो गोद्विजघ्नाश्च परो दारो धनाद्रितः उदीतः स्तमितप्रायः अल्पो सत्याल्पो अल्पकायुषः असंस्कृतः क्रियाहीना रजसा तमसा वृतः प्रजास्ते भक्षयिष्यन्ति म्लेच्छा राजन्नरूपिणः तन्नाथस्ते जनपदः तच्छीलाचारो वादिनः अन्न अन्नतो राजभिश्च क्षयञ्जस्वन्ति पीडितः। इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां द्वादश स्कन्धे राजवंशानुकीर्तनं नाम प्रथमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां द्वादश स्कन्धे द्वितीय अध्याय प्रारंभ। श्री सुक उवाच ततश्चानु दिनं धर्मः सत्यं शौचं क्षमादया कालेन बलिया राजन् नाक्षन्ति आयुर्बलं श्रुतिः वृत्तमेव कलोनीनां जन्माचारो गुणादयोः धर्मन्याय व्यवस्थायां कारणं बलमेव हि दाम्पत्यरभिरुचिर्हेतुर्मयैव व्यवहारिके स्त्रित्वे पुंस्ते च हि रतिर्विप्रत्ये सूत्रमेव हि लिङ्गोमेवाश्रमम् आख्यातौ अन्न अन्यापत्तिकारणम् अवृत्त्वा नायो दौर्बल्यं पण्डित्वे चापलं वचः लिङ्गोमेवाश्रमम् आख्यातौ अन्न अन्यापत्ति कारणम् अवृत्त्वा नयो दौर्बल्यं पाण्डित्ये चापलं वचः अनड्डत्वैवा साधुत्वे साधुत्वे दम्भ एव तु शिकार एव चोद्वाहे स्नानमेव प्रसाधनं दूरेवार्जयनं तीर्थं लावनं केशोधारणम् उदरं भरता स्वार्थो सत्त्वे ध्राष्टमेव हि द्राक्षं कुटुम्बस्य भरणं जशु अर्थे धर्मसेवनम् एवं प्रजाभिर्दुष्टाभिर्राकीर्णे खितिमण्डले ब्रह्मो बीटो खत्रो शूद्राणां जो बली भविता नृपः प्रजा हि लुब्धै राजन्नैर्निघृन्नैर्दस्युधर्मभि आच्छिन्न दारुद्रविणा यः सन्ति गिरिकाननं शाको मूलामीशो क्षौद्रो फलो पुष्पाष्टिभोजना अनावृष्टा विनक्षन्ति दुर्भिक्षो करपीडितः शीतो वातातपो प्राप्रीण हिमैरन्न अन्नतो प्रजः खुत्तिडभ्यां व्याधिभिश्चैव सन्तप्सन्ते च चिन्तया त्रिंशद्विंशति वर्षाणि परमायुः कलोनीनां क्षीयमानेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतां धर्मे नष्टे वेदोपथे नृणां पाषण्डपचुरे धर्मे दस्यु प्रायेषु राजसु चौर्जानृतो वृथा हिंसा नानावृत्तिषु वै नृषु शूद्रप्रायेषु वर्णेषु छाग्प्रायेषु धेनुषु गृहो प्रायेषु आश्रमेषु जौन प्रायेषु बन्धुषु अनुप्रायाशोधिषु अनुप्रायाशोधिषु समीप्रायेषु स्थानुषु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मषु इत्थं कलो गतोप्राये जनेषु खरधर्मिषु
धर्मोत्रानायु सत्येन भगवानो अवतरिष्यति चराचर गुरुर विष्णु ईश्वर स्वाखिलात्मनः धर्मोत्रायं साधूनां जन्म कर्म पनुत्वये संबलो ग्रामो मुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णु जससो कलिः प्रादुर्भविष्यति अश्वम् आशुगम् आरुध्यो देवदत्तम् जगत्पतिः अशीना साधु दमनम् अष्टै सर्जो गुणान्वितः विचरन्नाशुना खौन्याम् हयेना प्रतिमद्युतिः नृपोलिङ्गाच्छदो दस्यून कोटीशो निहनिष्यति अथो तेषां भविष्यन्ति मनांसि विशदानि वै वासुदेवाङ्गो रागाति पुण्यो गन्धान्निलस्पृशां पौरो जानुपदानं वै हतेषु अखिलदस्युषु तेषां प्रजाविसर्गस्य स्थविष्ठः सम्भविष्यति वासुदेव भगवति सत्त्वं मूर्तौ हृदि स्थिते जदावतीर्ण भगवान् कल्कीर्धर्मपतिर्हरिः कृतं भविष्यति तदा प्रजाशूनि जदा अवतीर्ण भगवान् कल्कीर्धर्मपतिर्हरिः कृतं भविष्यति तदा प्रजाश्रुतिश्च सात्विकी यदा चन्द्रश्च सूर्यश्च तदा त्रिश बृहस्पति एकरासौ शमेष्वन्ति भविष्यति तदा कृतं जे अतीता वर्तमाना जे भविष्यन्ति च पार्थिवाः ते त उद्देशतः प्रोक्ता वंशीयाः सोमसूर्ययोः आरोभ्यो भवतो जन्म जावद् नन्दाभिषेचनम् एतद्वर्षो सहस्रन्तु शतं पञ्चोदशोत्तरं सप्तोर्षीणान्तु जौ पूर्वौ दृश्येते उदितौ दिवि तयस्तु मध्ये नक्षत्रं दृश्यते यत् समं निशि तेनैव ऋषयो युक्तात् तिष्ठन्ति अब्दोशतं नृणां ते त्वदीये दियः कालो अधुना चाश्रितामगः विष्णोर्भगवतो भानुः कृष्णाख्यो असौ दिवं गतः तदा विशात् कलिर्लोकं पापे यद्रमते जनः यावत् च पादपद्माभ्यां स्पृशन्नास्ति रमापतिः तावद् कलिर्वै पृथिवीं पराक्रन्तुं न च सकत् जदा देवर्षयोः सप्तो मघासु विचरन्ति तदा प्रवृत्तस्तु कलिर्दादशाब्दो शताप्तकम् जदा मघाभ्यो जस्यन्ति पुडवासारं महर्षयोः तदा नन्द्यात् प्रभृतेषु कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिवं यातः तस्मिन् एव तदा हनि प्रतिपन्नं कलियुगम् इति प्राहुः पुराविदः दिव्यावदानं सहस्रान्ते चतुर्थे तु पुनः कृतम् भविष्यति तदा नृणां मनोमात्मो प्रकाशकम् इति एषो मनवो वंशो यथा संख्यायते भुवि तथा बीटो शूद्रो विप्राणां तास्ताग्या युगे युगे एतेषां नाम लिङ्गानां पुरुषाणां महात्मनां कथामात्रावशिष्टानां कीर्तिरेव हि स्थिता भुवि एतेषां नाम लिङ्गानां पुरुषाणां महात्मनं
कथा मात्रावशिष्टानां कीर्तिरेव स्थिता भुवि देवापि शान्तनुर्भ्राता मरुश्चेक्षाकुवंशजः कलापग्राम आसते महायोगो बलान्वितौ एतौ इहेतो कलेरन्ते वासुदेवान् शिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववाद प्रतिश्वतः कृतं तेतादापरञ्च कलिश्चेति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते राजन् एते मया प्रोक्ता नरो देवास्तथा परि भूमौ मम त्वं कृत्वान्ते हित्ते मां निधनं गतः कृमिबीटभस्मो संज्ञान्ते राजन्नाम्नो ऽपि यस्य च भूतद्रुक् तत्कृते स्वार्थं किं वेदो निरयो यतः कथं श्रेयम् अखण्डा भू पूर्वैर्मे पुरुषैर्धिता मत्पुत्रस्य च पौत्रस्य मत्पूर्वावंशजस्य वा तेजो अवन्नमयं कायं गृहीत्वात्मोतया बुधा महिं ममोतया च भौ हित्वान्ते अदर्शनं गतः जो हित्वान्ते अदर्शनं गतः जे जे भूपतयो राजन् भुञ्जते भुवमोजसा कालेन ते कृत्वा सर्वे कथामात्रा कथासु इति श्रीमद्भागवते महापरमहंससंहितायां वैयासिक्यां द्वादशस्कन्धे कलिधर्मो नाम द्वितीयोऽध्यायः समाप्तः। अथो श्रीमद्भागवते महापरमहंससंहितायां वैयासिक्यां द्वादशस्कन्धे तृतीयोऽध्यायः प्रारम्भः। श्रीसुकवाच दृष्ट्वात्मनि जये व्याघ्रानुनिपानो हसति भूरियम् अहो मा जिजिगीषन्ति मृत्युः किरणका निपः काम एषो नरेन्द्राणां मोघो साद् विदुषाम् अपि जेनो फेनो पमे पिण्डे जे अति विश्रम्भिता निपः पूर्वं निर्जित्तो सर्वर्गं जेषां राजमन्त्रिणः ततो सचिवो पौराप्त करीन्द्रान् अशोकण्टकान् एवं क्रमेण जेष्यामः पृथिवीं सागरमेखलाम् इत्याशाबद्धहृदया न पश्यन्ति अन्तिके अन्तकं समुद्रावरणां जित्वा मां विशन्ति अद्धिमो यसा कियद् आत्मोजयस्वैतत् मुक्तेरात्मोजये फलं समुद्रावरणां जित्वा मां विशन्ति अद्धिमो यसा कियद् आत्मोजयस्वैतत् मुक्तेरात्मोजये फलम् जान विसृज्यैव मनः स्तत्सुताश्च कुरुद्वह गता यथागतं युद्धे तान् मां जेष्वन्ति अबुद्धयोः मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रह जयते हि असतां राज्ये ममता बद्धो चेतसाम् ममैवेयं मही कृत्स्ना न ते मूढेति वादिनः ममैवम् एयं मही ममैवेयं ममैवेयं मही कृत्स्ना कृत्स्ना न ते मूढेति वादिनः स्पर्धमाना मिथो घ्नन्ति म्रियन्ते मत्कृते नृपः पृतुः पुरुरवा गाधिर्नहुषो भरतो अर्जुनः मान्धाता सगुरो रामः खट्याङ्गो धुन्धुहारुगु
त्रीनो बिंदुर्जजातिश्च सर्याति संतुनो संतनुर्गयो भगीरथ कुबलायस्स कुकुत्स्थो नैषोधो नृगः हिरण्यकशिपुर्वृत्तो रावणो लोको रावणः नमोचिः शंबरो भौमो हिरण्याक्ष अथो तारकः अन्ये च बहवो दैत्या राजनो जे महेश्वरः सर्वे सर्वविदः सुरः सर्वे सर्वो जितो अजितः ममतां मयि अवर्तन्तो ममतां मयि अवर्तन्तो कृत्वच्वैर्मर्तो धर्मिनः कथावशेषः कलेन हि अकृतार्था कृता विभो कथा इमास्ते कथिता मह्यसां वितायो लोकेषु जसो परेयुषां ज्ञानवैराग्यो विवक्षया विभो वचो विभूतिर्न तु पारमार्थं यस्तुत्तमश्लोको गुणानुवादः संगीयते अभिघ्नम् अमङ्गलघ्नः तमेव नित्यं शृणुमादभिघ्नं कृष्णे अमलां भक्तिम् अभीप्समानः श्रीराजुवाचो केनोपायेन भगवान् कलेर्दोषानो कलु जनः विधोमिष्यन्ति उपोचितांस्तन्मे ब्रूहि यथा मुनि जुगानि जुगधर्मांश्च मानं प्रणयो कल्पयो कालस्येश्वररूपस्य गतिं विष्णोर्महात्मनः श्रीशुकुवाचो कृते प्रवर्तते धर्मश्चतुष्पाद तज्जनैर्धितः सत्यं दया तपो दानम् इति पादा विभोर्निप संतुष्टः करुणा मैत्रः शान्ता दान्ता तितिक्षवः आत्मा रामः समदृशः प्रायशो श्रवणा जनः तितायं धर्मपादानं तुर्यांशो ह्रियते शनै अधर्मपादैरनृतो हिंसा संतोष विग्रहै तदा क्रिया तपो निष्ठा नाति हिंसा नलंपटा त्रयीर्वर्गिकास्त्रयीविद्धा वर्णा ब्रह्मोत्तरा निपो तपः सत्तो दयादानेषु अर्धं ह्रसति दापरे हिंसातुष्टि अनृतद्देशैर्धर्मस्वाधर्मलक्षणै जशोस्जशस्सीन जशस्सीन महाशीलः श्राद्धायाध्यायने रतः आद्या कुटुम्बिनो हृष्टा वर्णः खत्रोदियोत्तरा कलौ तु धर्मपादानं तुर्यांशो अधर्मो हेतुभिः एधमानैः क्षीयमानो हि अन्ते सोऽपि विनक्षति तस्मिन्नो लुब्धा दुराचारा निर्दयः शुष्कवैरिणः दुर्भगा भूरितर्षाश्च शूद्रो दासोत्तरः प्रजाः सत्यं रजस्तम इति दृश्यन्ते पुरुषे गुणः कालो संचोदितास्ते वै परिवर्तन्तो आत्मनि प्रभवन्ति यदा सत्ये मनोबुद्धि इन्द्रियाणि च तदा कृतयुगं विद्या ज्ञाने तपसि यद्रुचिः यदा कर्मसु काम्येषु भक्तिर्जससि देहिनां तदा त्रेता रजो वृत्तिरिति जानीहि बुद्धिमन् यदा लोभस्तु असन्तोषो मानो दम्भो अथो मत्सरः कर्मणां चापि काम्यानां दापरं तद् रजः स्तमः यदा मयान्वृतं तन्द्रा निद्रा हिंसा विषादनं शोको मोहौ भयं दैन्यं सकरिः स्तामसश्रितः
यस्माद् क्षुद्रो दृशोमर्ता क्षुद्रो भाग्या महासनः कामिनो वृत्तो हीनाश्च सैरिण्यश्च स्त्रियो अशतिः दस्योत्कृष्टा जनपदा वेदः पाषण्डो दूषितः राजनश्च प्रजाभक्षः शिष्णोदरो पराधियः अव्रता बटवो अशौचा भिक्षवश्च कुटुम्बिनः तपस्विनो ग्रामभाषा न्यासिनो अत्वार्थो लोलुपः हर्षकाया महाहारा भौर्यापत्ता गतो ह्रियः शशदकुटु शशदकटु कुभाषिण्यश्चौर्यो मायो उरुसाहसः हर्षकाया महाहारा भौर्यापत्ता गतो ह्रियः शशदकटुकुभाषिण्यश्चौर्यो मायो उरुसाहसः पनोरीष्वन्ति वै क्षुद्रा पनोरीष्वन्ति वै क्षुद्रः कीराटकुटकारिणः अनापदि अपि मंसन्ते वार्तां साधु जुगुप्सितं पतिं त्यक्षन्ति निर्दव्यं पतिं त्यक्षन्ति निर्दव्यं भृत्वा ओपि अखिलोत्तमं भृत्वं विपन्नं पतयुः कौलं गाश्च पायस्विनी पितृभातृसुहृदज ज्ञातिन हित्वा सौरतो सौहृदा ननान्द्रिश्यालो संवादा दीनः स्त्रैणा कलु नरः शूद्रः प्रतिग्रहीष्वन्ति तपोपेशोपजीविनः धर्मं भक्षन्ति अधर्मज्ञा अधिरुह्योत्तमासनं नित्यं उद्विग्नमनसो दुर्भिक्षो करकर्षिता निरन्ये भूतले राजन् अनावृष्टिभयातुरः वासो अन्नोपानशयनो व्यव्यायो स्नानभूषणै हीनः पिशाच सन्दर्शा भविष्यन्ति कलौ प्रजाः कलौ काकिन्निके ओपि अर्थे विगृह्यो त्यक्तसौहृदः त्यक्षन्ति च प्रियानो प्राणानो हनिष्यन्ति शकानपि न रक्षिष्यन्ति मनुजः स्थवीरौ पितरौ अपि पुत्रानो भार्यञ्च कुलजां क्षुद्रः शृष्णो दरम्भरः कलौ न राजन् जगतां परं गुरुं त्रिलोकनाथा नतपादपङ्कजं प्रायेण मर्ता भगवन्तमच्युतं जक्षन्ति पसन्द विभिन्नचेतसः जन्नामधेय म्रियमान आतुरः पतंस्खलन् वा विवसो गृणन् पुमान् विमुक्तो विमुक्तकर्मार्गलम् उत्तमां गतिं प्राप्नोति जक्षन्ति न तं कलूयनः पुंसां कलिकृतान् दोषान् द्रुव्यो देशात्मसम्भवान् सर्वान् हरति चित्रस्थो भगवान् पुरुषोत्तमः श्रुतः संकीर्तितो ध्यातः पूजितश्चाद्रितो अपि वा नृणां धुनोति भगवान् हृत्स्थो जन्मायुता शुभं यथा हिम्नि स्थितो बह्निर्दुर्वर्णं हन्ति धातुजम् एवम् आत्मगतो विष्णुर्जोगिनाम् अशुभाशयं विद्या तपो प्राणो निरोधो मैत्री तीर्थाभिषेको व्रतो दान जपैः नात्तन्तो शुद्धिं लभते अन्तरात्मा यथा हृदि स्थिते भगवति अनन्ते तस्माद् सर्वात्मना राजन् हृदिस्थं कुरु केशवं म्रियमानो हि अवस्थितस्ततो यासि परं गतिं म्रियमानैरभिधायो भगवान् परमेश्वरः आत्मभावं
नयति अंगो सर्वात्मा सर्वो संश्रयो कलेर दोष निधे राजन अस्ति हि एको महानुगुणः कीर्तनादेव कृष्णस्य मुक्तसंगः परं व्रजेत् कृते यद्धयतो विष्णुं तेतायं जजतो मुखै दापरे परिचर्यायं कलौ ताद हरिकीर्तनात् इति श्रीमद्भागवत महाप्रभुपरमहंस संहितायां वैयासिकां द्वादश स्कन्धे युगानुवर्णनं नाम तृतीय अध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्रभुपरमहंस संहितायां वैयासिकां द्वादश स्कन्धे चतुर्थो अध्यायः प्रारम्भः। शिशुकुमाच कालस्ते परमानादिर दीपरार्धौ अधीर्णप कथितो जुगमानंच श्रीनु कल्पोलया वपि। श्री सुकुमाचो कालस्ते परमानादिर दीपरार्धौ अधीर्णप कथितो जुगमानंच श्रीनु कल्पोलयौ अपि चतुर्युगो सहस्रन्तु ब्रह्मणो दीनमुच्यते संकल्पो यत्रो मनवश्चतुर्दशो विशाम्पते तदन्ते प्रलयस्तावत् ब्राह्मी रात्रिवृदाहृता त्रयो लोका इमे तत्रो कल्पन्ते प्रलयायो हि। एषो नैमित्तिकः प्रक्तः प्रलयो यत्रो विश्वसृक् शेते अनन्तासनो विश्वम् आत्मसात् कृतो चात्मभू दीपरार्धे तु अतिक्रान्ते ब्रह्मणः परमेश्विनः तदा प्रकृतयोः सप्तकल्पान्त प्रलयायो वै। एषो प्राकृतिको राजन् प्रलयो यत्रो लीयते अंडकोशस्तु संघ्यातो विघातो उपसादिते पज्जन्नः शतो वर्षाणि भूमौ राजन्न वर्षति तदा निरन्ने हि अन्य अन्यं भक्षमानः खुदार्दितः खयं यस्सन्ति सनकोय कालेन उपद्रुता प्रजः समुद्रं दैहिकं भौमं रसं संवर्तको रविः रश्मि भी पिबते घोरै सर्वं नैव विमुञ्चति ततो संवर्तको वह्निः संकर्षणो मुखत्थितः दहति अनिल वेगत्वः सुन्नानो भुवि वरान अथो भूविवरान अथो उपरि अधः समन्ताच्च शिखाभिर्वह्निः सूर्ययोः दह्यमानं विभाति अण्ड्यं विभात्यण्ड्यं दग्धो गोमयपिण्डवत् ततः प्रचण्डपवनो वर्षाणाम् अधिकं शतं परहौ संवर्तको वाति धूम्रं खं रजसावृतं ततो मेघो कुलानि अङ्गो चित्रो वर्णानि अनेकशः शतं वर्षाणि वर्षन्ति नदन्ति रभसस्वनै ततो एकोदकं विश्वं ततो एकोदकं विश्वं ब्रह्माण्डो विवरान्तरं तदा भूमेर्गन्धगुणं ग्रसन्ति आपो उदप्लवे ग्रस्तो गन्धातु पृथिवी प्रलया प्रलयत्वायु कल्पते अपां रसुमथो तेयः शालियन्ते अथो नीरसः ग्रसते तेयसो रूपं वायुः स्तद्रहितं तदा लीयते च नीले तेजो वायोः वायोः खं ग्रसते गुणं सवै विशति खं राजाहं ततश्च नवसो गुणं शब्दं क्रशति भूतादिर् नवः स्तमनो लीयते तोयसश्च
तैजसश्चेन्द्रियानि अंगो देवानो वैकारिको गुणै महानो ग्रसति अहंकारं गुणः सत्तादयश्चतं ग्रसते अव्याकृतं राजन् गुणानुकालेन चोदितम् न तस्सो कालावयवै परिमा परिणामादयो गुणः अनादि अनन्तमव्याक्तं नित्यं कारणमव्ययम् न यत्रो वाचो न मनो न सत्यं तमो रजो वा महदादयो अमि न प्राणबुद्धिन्द्रियो देवता वा न सन्निवेशः खलु लोककल्पः न स्वप्नो जाग्रत् न च तत् सुषुप्तं न खं जलं भूरनीलो अग्निरर्कः संसुप्तोवत् छुन्नोवत् प्रत्वर्कं तन्मूलभूतं पदमामनन्ति लयोः प्रकीर्तिः कहि एष पुरुषाव्यक्तयोर्जदा शक्तयोः सम्प्रलीयन्ते विवशः कालविद्रुतः बुद्धिन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयं दृश्यत्वाव्यतिरेकाभ्याम् आद्यान्तो वद्वस्तु यत् बुद्धिन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रमं दृश्यत्वाव्यतिरेकाभ्याम् आद्यान्तो वद्वस्तु यत् दीपश्चक्षुश्च रूपञ्च ज्योतिषो न पृथक् भवेत् एवं धी खानि मात्राश्च न सूरन् न सूरन्नोत्तमादृतात् बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति चोच्यते मया मात्रमिदं राजन् नानात्वं प्रत्यगात्मनि यथा जलधरा बमनि भवन्ति न भवन्ति च ब्रह्मणि इदं तदा विश्वम् अवयवी उदायपयत् सत्यं हि अवयवो प्रक्तः सर्वावयवो विनायो सत्यं हि अवयवो प्रोक्तः सर्वावयवो वयविनामिहो विनार्थेन प्रतीरन् पटस्येवाङ्गो तन्तवः यत् सामान्यो विशेषाभ्याम् उपलभ्येत स भ्रमः अन्नो अन्यापाश्रयात् सर्वं आद्यान्तवद् अवस्तु यत् विकारः ख्यायो मनोऽपि विकारः ख्यायो मनोऽपि प्रत्युग् आत्मानम् अन्तरा न निरूपो न निरूपो अस्ति अनुरपि साच्चेत् चित्समो आत्मवत् न हि सत्यस्य नानात्वम् अविद्वान् यदि मन्यते न हि सत्यस्य नानात्वम् अविद्वान् यदि मन्यते नानात्वं छिद्रयोर्यद् यद्वद् ज्योति ज्योतिषोर्वातयोरिव यथा हिरण्यं बहुधा समीयते नृभिः क्रियाभिर्व्यवहारवत्मसु एवं वचोभिर्भगवानधुक्षजो व्याख्यायते लौकिको वैदिकैर्जनै यथा घनो अर्को प्रभव अर्को दर्शितो हि अर्कांशभूतस्य च चक्षुषः स्तमः एवं तु अहं ब्रह्मण गुणः तदीक्षितो तद्दीक्षितो ब्रह्मांशकस्यात्मनो आत्मबन्धनः घनो
जदार्को प्रभव घनो जदार्को प्रभव विदीर्यते चक्षुः स्वरूपं रविः मिक्षते तदा जदा हि अहंकारो उपाधिरात्मनो जिज्ञासया नश्यति तर्हि अनुस्मरेत् यदैव मे तेन विवेकहेतिना मायामयाहङ्कारणात्मबन्धनं छित्त्वा च्युतात्मानुभवो अवतिष्ठति तमाहुरात्तान्तिकमङ्गो संप्लवं नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तपो उत्पत्ति प्रलयौ एके सूक्ष्माज्ञः संप्रचक्षति कालो स्रोतो जो वेनासु ह्रियमानसो नित्यदा परिणामीनाम् अवस्थास्ता जन्म प्रलयो हेतवः अनादि अन्तो बतानेन अनादि अन्तो बतानेन कालेन ईश्वरमूर्तिना अवस्था नैव दृश्यन्ते वियति ज्योतिषामिव नित्यो नैमित्तिकश्चैव तथा प्राकृतिकप्रलयः अत्यान्तिकश्च कथितो कालस्य गतिरीदृशि एतः कुरुश्रेष्ठो जगद्विधातुर्नारायणस्वाखिलसप्तधाम्नः लीलाकथास्ते कथितः समासतः क्रात्स्नेन नाजो ओपि अभिधातुम् ईशः संसार सिन्धुमति दुस्तरम् उत्तितिर्योर्नान्यप्लवो भगवतः पुरुषोत्तमस्य लीलाकथारसो निषेवनम् अन्तरेण पुंसो भवेद् विविधदुःखो दवार्दितस्य पुराणसंहितामेतां ऋषिर्नारायणो अव्ययोः नारदायो पुरा प्राहो कृष्णो दैवायनाय स वै मह्यं महाराज भगवान् भद्रायणः इमां भगवतीं प्रीतः संहितां वेदोसन्वितां एतां वक्षति असौ सूतो ऋषिभ्यो नैमिषालयि दीर्घो सत्रे कुरुश्रेष्ठो संस्पृष्टो शनकादिभिः इति श्रीमद्भागवते महाप्राणे परमहंसस्य संहितायां वैयासिक्यां द्वादशस्कन्धे चतुर्थोऽध्यायः समाप्तः। अथो श्रीमद्भागवते महाप्राणे परमहंसस्य संहितायां वैयासिक्यां द्वादशस्कन्धे पञ्चमोऽध्यायः प्रारम्भः। शिशुकुवाचो अत्रानो वर्णते अभिक्षणं विश्वात्मा भगवान् हरिः जशो प्रसादजो ब्रह्मा रुद्रो क्रोधं समुद्भवः त्वं तु राजन् मरिष्यति पशुबुद्धिमिमां जहि न यातः प्रागभूत अद्दो देहोवा त्वं न नक्षसि न भविष्यसि भूत्वा त्वं पुत्रो पौत्रादि रूपवान् बीजाङ्कुरवत् देहादेर्व्यतिरिक्तो यथा नलः स्वप्ने यथा शिरश्छेदं पञ्चत्वादात्मनो स्वयं यस्माद् पश्यति देहस्यो ततो आत्मा हि अजो अमरः घटे भिन्ने घटाकाशो आकाशः साद् यथा पुरा एवं देहे मृते जीवो ब्रह्म सम्पद्यते पुनः मनः सृजति वै देहानो गुणानो कर्माणि चात्मनः तन्मनः सृजति माया ततो जीवस्व संस्कृतिः स्नेहाधिष्ठानो वर्ताग्निर्संयोगो जावदीयते तावद्दीपस्य दीपत्वमेवं देहकृतो भवः रजः सत्त्वतमो वृत्ता जायते अथो विनश्वति
न तत्रात्मा स्वयं ज्योतिर्जो व्यक्ता व्यक्तयो परः आकाश इवो चाधारो ध्रुवो अनंतो उपोमस्ततः एवं आत्मानं आत्मास्थम आत्मन्नैवामृषो प्रभु बुद्ध्यानुमानगोर भिन्या वासुदेवानुचिन्तया चोदितो विप्रवाक्येन न त्वं धक्षति तक्षकः मृत्यो वो नोपो धक्षन्ति मृत्यूनां मृत्युमीश्वरम् अहम् ब्रह्म परमं धाम ब्रह्माहम् परमं पदम् एवं समीक्षो चात्मानं आत्मनि अधायो निष्कले दशन्तं तक्षकं पादे लेलिहानो विशानलै न द्रक्षसि शरीरञ्च विश्वञ्च पृथगात्मनः एतत्ते कथितं तातो जगात्मा पृष्ठवानो निपो हरेर्विश्वात्मनोश्चेष्टां किं भूयो श्रुतमिच्छसि इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां दशमस्कन्दे ब्रह्मोपदेश नाम पंचमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादशस्कन्दे षठो अध्यायः प्रारम्भः। शिशुतोवाच एतत् निशम्य मुनिना अभिहितं परीक्षेदो व्यासात्मजेन निखिलात्मदृशा समेन तत्पादमूलम् उपसृत्य न तेन मूर्धा बध्याञ्जलिः स्तम् इदमाहोश विष्णुरातः। श्रीराजुवाच सिद्धोऽस्मि अनुगृहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षात् अनादिनिधनो हरिः नात्यद्भुतमहं मन्ये महताम् अच्युतात्मदाम् अग्नेषु तापतप्तेषु भूतेषु यदनुग्रह पुराणसंहितामेताम् अश्रौष्म भवतो वयं यस्याद् खलु उत्तमश्लोको भगवानु अनुवर्णते भगवान् स्तक्षकादिभ्यो मृत्युभ्यो न बिभेमि अहं प्रविष्टो ब्रह्म निर्वाणम् अभयं दर्शितं तया अनुजानिहि मां ब्रह्मन् वाचं जच्छामि अधक्षजे मुक्तो कामाशयं चेतः प्रवेशो विसृज्यामि अशून अज्ञानञ्च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं। श्रुतोवाचो इत्युक्तः स्तदनो ज्ञापो भगवान् भद्रायणिः जगाम भिक्षुभिः स्वाकं नरो देवेन पूयितः परीक्षित अपि राजर्षिरात्मनि आत्मनम् आत्मना समाधाय परं दधु अस्पन्दाशूर्यथा तरुः प्राक्कूले बर्हिश्वासीनो प्राक्कूले बर्हिश्वासीनो गङ्गाकूलं गङ्गाकूल उदनमुखः ब्रह्मभूतो महायोगी निःसङ्गश्छिन्न संशयुः तक्षकः प्रहीतविप्रः क्रुद्धेन द्विजमन्नुना हन्तुकाम नृपं गच्छन् ददर्श पथिकश्यपं त्वं तर्पयित्वा द्रविणैर् निवर्तो विषहारिणं द्विजो रूपो प्रतिच्छन्नः कामरूपो अदशत् नृपं ब्रह्मभूतस्य राजर्षेर्देहो अहि गरलाग्निना
बभूवो भस्म स्वात्सत्तो पश्यतां सर्वदेहिनां हाहाकारो महानासीद् भूमिखे दिक्षु सर्वतः विस्मिता हि अभवन् सर्वे देवासुरो नरादयुः देवो दुन्दुभयो नेदुर् गन्धर्वाप्सरसो यज्ञुः बभृशु पुष्पो वर्षाणि विबुधा साधुवादिना जन्मे जयः स्वापितरं श्रुत्या तक्षको वक्षितं यथा जुहावो संक्रुद्धो नागान शत्रे सह द्विजयी अपश्यंस्तक्षकं तत्रो राजा परीक्षित द्विजान उवाच तक्षकः कस्मात् न अपश्यंस्तक्षकं तत्रो राजा परीक्षितो द्विजान उवाच तक्षकः कस्मात् न दह्येतो उरगाधमः तं गोपायति राजेन्द्रो शक्रुः शरणमागतं तेन संस्तोवितः सर्पोस्तस्मात् नाग्नो पतति असौ परीक्षित इति श्रुत्वा परीक्षितो अपश्यंस्तक्षकं तत्रो राजा परीक्षितो द्विजानो उवाच तक्षकः कस्मात् न दह्येतो उरगाधमः तं गोपायति राजेन्द्र शक्रुः शरणमागतं तेन संस्तोवितः सर्पः तस्मात् न अग्नौ पतति असौ परीक्षित इति श्रुत्वा प्राहोर्द्विजो उदारुधि सहेन्द्रो तक्षको विप्रा नाग्नौ किम् इति पात्तते तच्छ्रुत्वा जुहुर्विप्रा सहेन्द्रं तक्षकं मखि तक्षकासु पतोषु एहो सहेन्द्रेण मरुत्पता इति ब्रह्मोदिताक्षेपै स्थानादिन्द्रो प्रचालितः बभूवो संभ्रान्तमतिः स्वाभिमानः सतक्षकः तं पतन्तं विमानेन सह तक्षक अम्बरात् विलोक्याङ्गिरसः प्राहो राजानं तं बृहस्पतिः नैषो तया मनुष्येन्द्रो वधम् अर्हति सर्पराटो अनेन पीतम् अमृतम् अथवा अजरामरः जीवितं मरणं जन्तोर्गतिं सेनैव कर्मणा राजंस्ततो अन्यो नास्ति अश्वो प्रदाता सुखदुःखयो सर्पोश्चौराग्नि विद्युद्भो खुत्तिडो बाध्यादिभिर्निपो पञ्चतम् इच्छति जन्तुर्भुङ्क्तो आरब्धकर्म तत् तस्माद् शत्रुमिदं राजन् संस्थियताभिचारिकं सर्पा अनागसो दग्धा जनैर्दिष्टं हि भुञ्जति सुतोवाचो इत्युक्तः स तथेति आहु महर्षेर्मानयनो वचः सर्पो शत्राद् उपरतः पूजयामासो वाक्पतिं सैषा विष्णोर्महामाया बद्धया लक्षणायया सैषा विष्णोर्महामाया बद्धया लक्षणायया मह्यन्ती यस्वैवात्मभूता भूतेषु गुणो वृत्तिभिः न यत्रो दम्भित्वभया न यत्रो दम्भित्वभया विराजिता मयात्मोवादे असकृद् आत्मवादिभिः न यद् विवादो विविधस्तदाश्रयो मनश्च सङ्कल्पो विकल्पवित्तियत् न यत्रो सृज्यं सृजतो उभयोः परम् श्रेयश्च जीवस्त्रीभिरन्नितोऽहम्
तदेतद् उत्सादितो बाध्यबाधकं निषिद्धो चोरमेण विरमेत तत् मुनिः परं पदं वैष्णवं मामनन्ति तत् जन्नेति नेति इति अतद् उत्सिक्षवः पदं परं पदं वैष्णवं आमनन्ति तत् जन्नेति नेति इति अतत् उत्सिक्षवः विसृज्य दौरात्म मनोन्न सौहृदा हृद्योपो गुह्यावसितं समाहितोय त एतद् अधिगच्छन्ति विष्णोर्यात् परमं पदम् अहं ममेति दौर्जन्यं न जेषां देहोगे होजम् अतिबादां तितिक्षेत नावमन्येत कञ्चनो न चेमां देहमाश्रित्यो वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाया कुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संहृति संहिताद्धोगामिमां नमो भगवते तस्मै कृष्णाया कुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संहिताद्धोगामिमां श्रीसौनुकुवाचो पैलादिभिर्व्यासशिष्यैर् वेदाचार्योर्महात्मभिः वेदाश्च कथिता वास्ता एतत् सम्याभिधेयिन श्रीसुत उवाच समाहितात्मनो ब्रह्मन् ब्रह्मणो परमेष्ठिनः हृदाकाशात् अभुद्नादो वृत्तिरोधाद् विभावति जदुपासनया ब्रह्मण योगिनो मलमात्मनो दव्यक्रियाकारकाख्यं धुत्वा यान्ति अपुनर्भवं ततो अभूत् त्रिवृद्ओंकारो जो अव्यक्तो प्रभवः सराट् तत्तत् लिंगं भगवतो ब्रह्मणः परमात्मनः श्रृणोति य इमं स्फोटं सुप्तो सत्रे च सुन्नदृक् जेनो वाग्व्यज्यते यस्सो व्यक्तिराकाशो आत्मनः स्वधामनो ब्रह्मणो साक्षात् वाचकः परमात्मनः स सर्वमन्त्रोपनिषद् वेदो बीजं सनातनम् तस्यो हि आसंस्त्रयो वर्णा अकाराद्या भृगुद्बहो धारयन्ते ज्वैस्त्रयो भावागुणो नामार्थवित्तयोः ततो अक्षर समाम्नायम् अश्रीयाद् भगवान् अजोः अन्तस्तो समो सरोस्पर्शो हर्षो दीर्घादिलक्षणम् तेनासौ चतुरो वेदांश्चतुर्भिर्वदनैर्विभुः सव्याहृति कानो सोऽङ्कारांश्चतुर्होत्रो विवक्षया पुत्रान् अध्यापयत्वांस्तु ब्रह्मर्षिणो ब्रह्मकोविदानो ते तु धर्मोपदृष्टारः सपुत्रेभ्यो समादिशन् ते परम्परा प्राप्तः तत्तत्सृष्यैर्धृतव्रतैः चतुर्युगेषु अथो व्यास्तादापुरादौ महर्षिभिः क्षीणायुषः क्षीणो सत्यानो दुर्मेधानो वीक्षोकालतः वेदानो ब्रह्मर्षयो व्यासनो हृदि स्थाच्युतचोदितः अस्मिन् ओपि अन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्मेशाद्वैर्लोकपालैर्जाचितो धर्मगुप्तये पराशरात् सत्त्वोवत्याङ्गशाङ्गशोकलया विभुः अवतीर्णो महाभागो वेदंश्चक्रे चतुर्विधम् ऋग् अथर्व यजुःसाम्नम् राशीनोद्धृत्वो वर्गशः चतस्रः संहृतांश्चक्रे मन्त्रैर्मणिगणा इव तासां तु चतुरो शिष्यानुपाहुयो महामतिः
एकैकां एकैकां संहितां ब्रह्मन् एकैकस्मै ददौ विभुः पैलायो संहितां आद्यां बहविष्याख्याम् उवाचः वैशापयनो संज्ञायो निगदाक्षं यजुर्गणं साम्नायं जैमिनये प्राहुः तथा छन्दोगो संहितां अथर्वाङ्गिरसिं नाम स्वशिष्यायो सुमन्तवे पैलोः स्वसंहिताम् ऊचे इन्दोः प्रमित्वये मुनिः बास्कलायो च सो ओपि आहो शिष्येभ्यो संहितां सकां चतुर्धा वास्यो बोद्धायो जाग्यो बल्कायो भार्गव पराशरयाग्निमित्रे इन्द्रोः प्रमितिरात्मवान् अध्यापयत् संहितां स्वां मण्डूकेयं ऋषिं कविं तस्यो शिष्यो देवमित्रः सौहर्यादिभ्यो उचिवान् साकल्यस्तत्सुतो स्वान्तु पञ्चधा व्यासो संहितां वात्सो मुदगलश्वालियो गोखल्लो शिशिरेषु अधात् जातु कर्णस्यो तत्शिष्यो सनिरुक्तां स्वसंहितां बलाकपैर्लजा बालो वीरजेभ्यो ददौ मुनिः यातु कर्णस्य तत्शिष्यः सनिरुक्तां स्वसंहितां बलाकपैलो जाबालो वीरजेभ्यो ददौ मुनिः बास्कुली प्रति शाखाभ्यो बालोखिल्याख्यो संहितां बास्कुलिः प्रति शाखाभ्यो बालोखिल्याख्यो संहितां चक्रे बालायो निर्भज्यः काशारश्चैव त्वां ददुः बहुवृश्चः संहिता हि एता एभिर्ब्रह्मर्षिभिर्धिताः श्रुत्वैत्वच्छन्दसां व्यासं सर्वपापै प्रमुच्यते वैश्यपायन शिष्या वै चरकाद्धर्यो अभवन् यच्चेरुर्ब्रह्महत्याङ्ह खपनं सगुरुर्व्रतं याज्ञवल्कश्च तत्शिष्यो आहाहो भगवन् कियत् चरितेन अल्पोसाराणां चरितेन अल्पोसाराणां चरिष्ये अहं दुश्चरं सुदुश्चरम् इत्युक्तो गुरोरपि आहो कुपितो जाहि अलं तया विप्रौ अमन्त्रा शिष्येन मदधीतं त्यज्यासु इति देवरातः सुतः सोऽपि छर्दित्वा यजुषां गणं ततो गतो अथो मुनयोः ददृशुस्थानो यजुर्गणान् यदुंसि तित्तिरा भूत्वा तल्लोलुपो त्वया ददुः त्वैत्तोरीया इति यजुः शाखा असो नो सुपेशलः याज्ञवल्कोस्तथो ब्रह्मं छान्द्यांसि अधिगवेशायन् याज्ञवल्कोस्ततो ब्रह्मं छन्द्यांसि अधिगवेशयन् गुरोरविद्यमानानि सुतपस्ते अर्कमीश्वरं श्रीजगवल्कुवाचो ॐ नमो भगवते आदित्यायाखिलो जगताम् आत्मस्वरूपेण कालो स्वरूपेण चतुर्विधो भूतो निकायानां ब्रह्मादिस्तम्भो पर्यन्तानाम् अन्तर्हृदयेषु बहिरोऽपि चाकाशो इवोपाधीनाम् अव्यवधीयमानो भवानेको एव खनो लवो
निमेषावयवो उपोचितो संवत्सरो गणेन आपामा संवत्सरो गणेन अपामादानो विसर्गाभ्याम इमाम लोको यात्रम अनुवहति यदूहो बाबु विबुधर्षभो सवितरदस्तपोति अनुशवनो महोरहाम नायो विधीनो उपोतिष्ठ मानानाम अखिलो दुरितो ब्रिजिनो बीजौ अवभर्जनो भगवतो समभिधीमहि तपनमण्डलम् य इहो बावो स्थिरो चरो निकरानाम निजो निकेतनानाम मनो इंद्रियासु गणानामात्मनः स्वयं आत्मांतर्यामी प्रचोदयति या एवम एवम लोको मति करालो वदनांधकारो संज्ञा जगरो ग्रहो गलितम मृतकमीवो विचेतनम अबो लोक्यानुकंपया परमो कारुणिको इक्षयैवोत्थाप्याहरः अहरः अनुसवनम् श्रेयसि स्वधर्माख्यात्मावस्थाने पवर्तयति अवनिपति रिबासाधुनां भयम् उदीयन् अटति परितो आशापालैस्तत्रो तत्रो कमलोकुशाञ्जलिभिरुपोहृतार्हण अथोह भगवान्स्तवो चरणोनलिन जुगलं त्रिभुवनो गुरुभिरभिवन्दितम् अभिवन्दितमहं मया तु याम यजुष्काम उपोसरामिति श्रुतोवाचो एवं स्तुतो स भगवान् बाजीरूपो धरो रविः यजुंसि अयातुयामिनि मुनये अददात् प्रसादितः यजुर्भिरकरोच्छाखा दशो पञ्चशतैर्विभुः जगृहूर्बाजो संन्यस्ता कान्या माध्यं दिनादयुः जैमिने श्यामगोश्वासित् सुमन्तस्तु स्तनयो मुनिः सुस्वांस्तु तत्सुतस्ताभ्यो ताभ्यं एकैकां प्राहु संहितां सुकर्मणा चापि तत्सृष्यः सामो वेदो तरोर्महान् सहस्रो संहिता भेदं चक्रे साम्नां ततोदिज हिरण्यनावः कौशल्यः प्रश्नञ्जिञ्च अगेन हिरण्यनावः कौशल्यः प्रश्नञ्जिश्च सुकर्मन अगेन हिरण्यगर्भः कौशल्यः प्रश्नञ्जिश्च सुकर्मणः शिष्यौ जगृहीतुश्चान्न अवान्तो ब्रह्मवित्तमः उदीच्यः सामगा शिष्या आसनो पञ्चशतानि वै पोषञ्जावन्तायोश्चापि अगेन उदीच्यः सामगः शिष्या आसनो पञ्चशतानि वै पौषञ्जावन्ति अगेन उदीच्यः सामगः शिष्या आसनो पञ्चशतानि वै पौषञ्जावन्तयोश्चापि तांश्च प्राच्यान् प्रचक्षति अगेन उदीच्यः सामगः शिष्या आसनो पञ्चशतानि वै पौषञ्जावन्तयोश्चापि तांश्च प्राच्यान् प्रचक्षति लौगाख्येर्माङ्गलिः
कुल्लः कुशीदः चुक्षिरेव च ओषंजी शिष्याजगृहो संहितास्ते शतम शतम कृतो हिरण्यनाभस्यो चतुर्विंशति संहिता शिष्यो उच्चे शिष्येभ्यो शेषा आवंतो आत्मवान इति श्रीमद्भागवत जी महापुराण परमहंस संहितायां द्वादश स्कंदे वेद शाखा प्रणयनम नामो षष्ठोऽध्यायः समाप्तः अथो श्रीमद्भागवत जी महापुराण परमहंस संहितायां वैयासिक्षां द्वादश स्कंदे सप्तम अध्यायः प्रारंभः शिशुतुवाचो अथर्ववित् सुमन्तस्यो शिष्यम् अध्यापयत् स्वकाम् संहितां सोऽपि पत्थायो वेदो दर्शायो चोक्तवान् शोक्नायो निर्ब्रह्म बलिर्मो दोषो पिप्पलायनि वेदो दर्शस्यो शिष्यास्ते पत्थो शिष्यान् अथो श्रृणु सुतोवाचो अथर्ववित् सुमन्तस्यो शिष्यम् अध्यापयत् स्वकाम् संहितां सोऽपि पत्थायो वेदो दर्शाय चोक्तवान् श्रोक्नायो निर्ब्रह्म बलिर्मो दोषो पिप्पलायनि वेदोदर्शस्य शिष्यास्ते पत्थो शिष्यान् अथो शृणु कुमुदः शुनको ब्रह्मन् जाज्वलिश्चापि अर्थो वित् बभ्रुः शिष्यो अथाङ्गिरसः सन्धोवायनो एव च अधीयतां संहिते दे स्वावर्णाद्यास्तथा परि नक्षत्रकल्पः शान्तिश्च कश्योपाङ्गिरसादयोः एते अथर्वानाचार्यः श्रेणु पौराणिकान् मुने तर्यारुणे कश्यपश्यो सावर्णीरकृतव्रणः वैश्योपायनो हारितौ षठो वै पौराणिक इमे अधीयन्तो व्यासशिष्यात् संहितां मत्पितुर्मुखात् एकैकाम् अहमे तेषां शिष्यः सर्वेषां समध्यागम् कश्यपो अहंच सावर्णी रामो शिष्यो अकृतव्रणः अधीमहि व्यासो शिष्याच्चत्तारो मूलसंहिता पुराणलक्षणं ब्रह्मन् ब्रह्मर्षिभिर्निरूपितं शृणुष्व बुद्धिमाश्रितो वेदो शास्त्रानुसारतः सर्गो अस्याथो विसर्गस्यो वृत्तिरक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरपाश्रयोः दशोभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदुः केचित् पञ्चोविधं ब्रह्मन् महदल्पो व्यवस्थया अव्याकृतो गुणक्षोभात् महतो स्त्रीवृतो अहम् भूतो सूक्ष्मेन्द्रियार्थानां संभवः सर्गो उच्यते पुरुषानो गृहीतानां मेतेषां वासो नामयोः विसर्गो अयं समाहारो बीजाद् बीजं चराचरं वृत्तिर्भूतानि भूतानां चराणाम् अचराणि च कृतास्येनो नृणां तत्रो कामाच्चो उदनायपि वा वृत्तिर्भूतानि भूतानां चराणाम् अचराणि च कृतास्येनो नृणां तत्रो कामाच्चोदनयायपि वा रक्षाच्युता भूतारेहा विश्वस्वानु जुगे जुगे
तिर्याग मर्तो ऋषि देवेशु हन्यन्ते जयस्त्रयी दिशः मन्नंतरं मनुर्देवा मनुपुत्रः सुरेश्वरः ऋषयो अंशावताराश्च हरिः सर्वविधमुच्यते राज्ञां ब्रह्मो प्रसूतानां वंशस्त्रैकालिको अन्नयोः वंशानुचरितं तेषां वृत्तं वंशोधराश्च ये नैमित्तिकः प्राकृतिको नित्यः आत्यन्तिकलयोः संस्थेति कविभिः प्रक्तोश्चतुर्धाश्यो स्वभावतः हेतुर्जीवो अश्यो सर्गादेर अविद्या कर्म कारकः यजञ्चानुसायिनं प्राहुरव्याकृतं मुता परि व्यतिरेकान्वयो यस्सु जाग्रत्स्वप्नो सुषुप्तिषु मायामयीषु तद्ब्रह्म जीववित्तेषु अपाश्रयः पदार्थेषु यथा द्रव्यं सन्मात्रं रूपो नामसु जीवादि पञ्चत्वान्तासु हि अवस्थासु जुतायुतं विरमेतो जदाश्चित्यं स्थित्वा वृत्तित्रयो स्वयं योगेनो वा यदात्मनं वेदेहाया निवर्तते एवं लक्षणो लक्षानि पुराणानि पुराविदः मनयो अष्टादशो प्राहो प्राहु खुल्लकानि महान्ति च ब्राह्म्यं पद्मं वैष्णवं च स्वैवं स्वैवं लिंगं गरुड़ स्वगारुडं नारदीयं भागवतम् अग्नेयं स्कांदो संगीतं भविष्यं ब्रह्मवैवत्वं मार्कण्डेयं सवामनं वराहं मात्स्यं कौर्मञ्च ब्रह्माण्याख्याम् इति त्रिषट् ब्रह्मन् इदं समाख्यातं सखा प्रणयनं मुनेः शिष्यो शिष्य प्रशिष्यानं ब्रह्म तेजो विवर्धनम् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादश स्कंदे सप्तम अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादश स्कंदे अष्टम अध्यायः प्रारंभः। श्री सनुकुवाच सुतो जीवो चिरं साधो वदो नो वदतां वरो तमसी अपारे भ्रमतां नीनां त्वं पारदर्शनः आहुश्चिरायुर्मृषिं मृकाण्डूस्तनयं जनः या कल्पान्तिः उर्वरितो येन ग्रस्तमिदं जगत् स वा अस्मत्कुलोत्पन्नः कल्पे अस्मिन् भार्गवर्षव नैवाधुनापि भूतानां संप्लवः कोऽपि जायते एको एकार्णवे ब्रह्मन् ददर्श पुरुषं किल वटोपत्रपुटे तोकं शयानन्तु एकमद्भुतं एषो न संशयो भूयानो श्रुतो कौतूहलं यतः तं न छिन्दे महायोगिन् पुराणेषु ओपि सन्मतः। श्रुतोवाचो प्रश्नस्तया महर्षे अहम् कृतो लोको भ्रमापः। श्रुतोवाचो प्रश्नस्तया महर्षे अहम् कृतो लोको भ्रमापः नारायणो कथायत्रु गीता कलिमलापः प्राप्तो दिजाति संस्कारो मार्कण्डेयोः पितुः क्रमात्
छंद्यांसी अधित्तो धर्मेन तपः श्रद्धायु संयुतः बृहद व्रतो धरः शांतो जटिलो बल्कलांबरः बिभ्राद कमंडुलम दंड्यम उपोभीतम समेखलम कृष्णाजीनम साक्षसूत्रम कुशांश नियमार्धये अग्नि अर्को गुरु विप्रात्मो स्वार्चयनो संधयोर हरिम सायं प्रातो स गुरवे भक्षम आहित्व बाग यतो भुजे गुरुवानु ज्ञातः सकित नोचेद उपोषितः एवं तपहो साध्यायो परो वर्षाणाम अजुतायुतम आराधयम ऋषिकेशम जिज्ञे मृत्युम सुदुर्जयम ब्रह्मा भृगोर भवो दक्षो ब्रह्मो पुत्राश्च जे अपरे नीदेवो पितृभूतानि तेनाशन्नति विस्मितः इत्थं बृहद् व्रतोधरः तपो श्रद्धाय संयमै दद्धौ अधक्षजं योगी धस्तो क्लेशान्तरात्मना तस्यैवं युञ्जतः चित्त्यं महायोगेन योगिनः व्यतीतायो महान् कालो मन्वन्तरो षडात्मकः एतत् पुरन्दरो ज्ञात्वा सप्तमे अस्मिन् किलान्तरे तपो विशङ्कितो ब्रह्मन् आरेभे तद्विघातनं गन्धर्वासरसो कामं वसन्तो मलयानिलो मुनये प्रेषयामासो रजः स्तोको मदौ तथा देवो हि तदाश्रमं जगमूर हिमाद्रे पार्श्व उत्तरे पुष्पभद्रा नदी यत्रो चित्राख्या च शिला विभो तदाश्रम पदं पुण्यं पुण्यो द्रुमो लतांचितं पुण्यो द्विजो कुलाकीर्णं पुण्यो अमलो जलाशयं मत्तो भ्रमर संगीतं मत्तो कोकिलकूजितं मत्तो बर्ही नटाटोपम मत्तदीयो कुलाकुलम वायुः प्रविष्ट आदायो हिमो निर्झरो सीकरानो सुमनोभी परिष्वक्तो बभौ उत्तम्बयनोस्मयम् उद्दत चंद्रो निशा भक्तो प्रवालः स्तवकालिभिः गोपो द्रुमो लता जालोई जालोई स्तत्रासीद कुसुमाकरः अन्नीयमानो गंधर्वैर् गीतो वादित्रो जूथकै अद्रिशता त्वचापेषु सः स्त्री जूथपतिः स्मरः हुत्वाग्निं समुपासीनं ददृशु शक्रकिंकरः मिलिताक्षं दुराधर्षं मूर्तिमन्तं इवानलं न नृतुस्तस्य पुरतः स्त्रियो अथो गायका जग्गुः मृदङ्गो विनापनो वैर्वाद्यं चक्रुर्मनोरमं सन्दधि अस्त्रो श्वः धनुषि कामः पञ्चमुखं तदा मधुर्मनोरजःस्तोको इन्द्रो भित्त्वा व्यकम्पयन् किरन्त्या पुञ्जीकोस्थल्यः कन्दुकै स्तनगौरवात् भृशम् उद्विग्नमध्यायः केशो वित्रस्तो शितश्रय ततस्तो भ्रमदृष्टेश्चलन्त्या अनुकन्दुकम् वायुर्जहार तद्वासः सूक्ष्मं कृटीतमेखलं विससर्जो तदा बाणं मत्वा त्वं स्वजीतं स्मरः सर्वं तत्राभवत् मोघम् अनीशस्यो यथोद्यमः त इत्थम् अपोकुर्वन्तो मुनेः स्तत्तेजसा मुने दह्यमाना निवृतुः त्व
प्रबुद्धाहिमीबार्भकः इति इन्द्रानुचरैर्ब्रह्मन् धर्षितो योगी महामुनिः जन्नागाद् अहमोभावं न तच्चित्रं महत्सूहि दृष्ट्वा निस्तेजसं कामं सगणं भगवान् सराट् श्रुत्यानुभावं ब्रह्मर्षेर्विस्मयं समगात् परं तस्यैवं युञ्जतश्चित्रं तपः श्रद्धाय संयमै अनुग्रहायाविरासीत् नरो नारायणो हरिः तौ शुक्लो कृष्णौ नवो कंजलोचनौ चतुर्भुजौ रौरवबलकलाम्बरु पवित्रपाणी उपोवीतकं त्रिविधकमण्डलं दण्डो मृजुञ्च वैनवं पद्माक्षमालामुतो जन्तुर्मायार्जनं वेदञ्च साक्षात् तपो एव रूपिण तपत्तत्त्वरेदवर्णोऽपिशङ्गरोचिसा प्रांशु दधानौ विबुधर्षभार्चितौ ते वै भगवतो रूपे नरो नारायणौ ऋषि दृष्टोत्थायो आदरेण उच्चैर्ननामङ्गेण दण्डवत् सतत् सन्दर्शनानन्दो निवृतात्मेन्द्रियाशयुः हृष्टरोमाश्रुपूर्णाक्षो न सेहे तौ उदीक्षितुम् उत्थाय प्राञ्जलिः प्रहव उत्सुक्याद् आश्लिषन् इव नमो नमो इति ईशानौ बभाषे गदगदयाक्षरं तयोरासनम् आदायो पादयोरवनिज्य च अर्हनेनानुलेपेन धूपमाल्यैरपूजयत् सुखमासीनौ प्रसादाभिमुखौ मुनि पुनरानमो पद्भ्यां गरिष्ठौ इदमवृत् श्रीमार्कण्ड्युवाचो कं वर्णयि तवो विभो जदूरीत असुः संस्पन्दते तमनु वाङ्मनो इन्द्रियाणि स्पन्दन्ति वै तनुभृतान् अजो सर्वायोश्च श्वाश्वापि अथापि भजतामसि भावबन्धुः मूर्ति इमे भगवतो भगवान् स्त्रिलोक्यः क्षमायतापो विरमाय च मृत्युजित्वै नाना बिभर्षि अवितु मन्यतोनुर्जथेदं सृष्टा पुनर्गशसि सर्वोमिवोर्ननाभि अगेन मूर्ति इमे भगवतो भगवान् स्त्रिलोक्यः क्षमायतापो विरमाय च मृत्युजित्वै नाना बिभर्षि अवितुम् अन्नतोनुरुजथेदं सृष्ट्वा पुनर्गशसि सर्वोमिवो पूर्णनाभिः तस्यावितुः स्थिरोचरेशितु रङ्घ्रिमूलं यत्स्थं न कर्मगुणो कावरजः स्पृशन्ति यद्वै स्तुवन्ति निनामन्ति जजन्ति अभिघ्नं धायन्ति वेदो हृदया मनयस्तदाप्तै नाना अन्यं तवाङ्घ्रि अपनयाद् अपवर्गमूर्तेः क्षेमं जनस्यो परीतो भियो ईशो विद्मः ब्रह्मा बिभेति अलमतो दीपरार्धदिष्णः कालश्यते किमुतो तत्कृतो भौतिकानं तद्वै भजामि अमृतोद्धियस्तवपादमूलं तद्वै भजामि अमृतोद्धियः स्तवपादमूलं हित्येदम् आत्मोच्छदि चात्मगुरोः परश्व देहादि अपार्थम् अशाद्
अशदन्ति अशदन्त्यम अभिज्ञमात्रम विन्देत ते तर्हि सर्वो मनीषितार्थम तद्वै भजामि अमृतोद्धियोस्तवोपादमूलम् हित्येदम् आत्मोच्छदि चात्म गुरोः परस्य देहादि अपार्थम् अशाद् अन्तम् अभिज्ञमात्रम् विन्देत ते तर्हि सर्वो मनीषितार्थम् सत्यं रजोस् रजोस्तमो इति ईशो तवात्मबन्धो मयामयः स्थितिलयो दयो हेतवो अश्यो लीलाधृता यदपि सत्तो मयि प्रशान्त्वयि नान्ये नृणां व्यासनो मोहोभियश्च जाभ्यां तस्मात् तवीहो भगवन् अथो तावकानां शुक्लां तनुं स्वाद्वैतां कुशला भजन्ति यत्सत्त्वतः पुरुषो रूपं शन्ति सत्यं लोको यतो भयं उतात्मो सुखं न च अन्यत् तस्मै नमो भगवते पुरुषाय भुम्ने विश्वाय विश्वगुरवे परो दैवताय नारायणाय ऋषये च नरोत्तमाय हंसाय संयतगिरे निगमेश्वराय जं यं वै न वेदो वितताक्षपथैर्भ्रमद्धि सन्त्यं स्वाख्येषु अशुषु हृदि अपि दृक्पथेषु तन्माययावृतमतिः स उ एव साक्षाद् आद्यास्त्वाखिलो गुरो रूपो साद्यो भेदं यं वै न वेदो वितोथाख्यपथैर्भ्रमद्धि सन्त्यं स्वाख्येषु अशुषु हृद्वपि दृक्पथेषु तन्माययावृतमतिः स उ एव साक्षाद् आद्यास्तवाखिलो गुरोरूपो साद्वेदं यद्दर्शनं निगमो आत्मोरहो प्रकाशं मह्यन्ति यत्रो कवयो अजोपरायतन्तः त्वं सर्वबाधविषयो प्रतिरूपशीलं वन्दे महापुरुषमात्मनि गुणो बोधम् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादशस्कन्धे श्रीनारायणस्तवो अष्टमो अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादशस्कन्धे नवमो अध्याय प्रारंभ। सुतोवाचो संस्तुतो भगवान इत्वं मार्कण्डेयेन धीमता नारायणो नरशकहो प्रीतो आहो भृगुद्वहम्। श्री भगवान वाचो भो भो ब्रह्मर्षि वर्जो असि सिद्धो आत्मो समाधिना मयि भक्त्यानना पायिन्या तपोहो श्रद्धायो संयमयि वयं ते परितुष्टः स्म तद्बृहद्व्रत च जयः वरं प्रतिच्छो भद्रं ते वरदोऽस्मि तदीप्सितं। श्रीऋषिवाचो जीतं ते देवदेवेश प्रपन्नार्ति हराच्युतो वरेन्नैतावतालं नो यद्भवान् समदिश्वतु गृहीत्वा जादयो यस्सो श्रीमत्पादाब्जदर्शनं। मनसा योगपक्येन स भवान् मे अक्षिगोचरः अथापि अम्बय पत्राक्षो पुण्यश्लोकशिखामने द्रक्षे मायां जयालोकः सपालो वेदोषद्भिदां। श्रुतोवाच इति इडेतो अर्चितो कामं ऋषिणा भगवान् मुने
तथेति सस्मयन प्रगाद बद्रियाश्रमाश्रमीश्वर तमेव चिंतयन अर्थम ऋषि स्वाश्रम एव स वशन अग्नि अर्को सोमांबु भू वायुर्व्यदात्मसु धायन सर्वत्र च हरिम भावो द्रव्यै रपूजयत कचित् पूजां विशस्मारो प्रेम प्रसोर संकृतः तस्य कदा भृगु श्रेष्ठो पुष्पो भद्रा तटे मुनेः उपासिनस्य संध्यायां ब्रह्मन् वायुरभूत् महान् तं चण्ड शब्दं समुदीरयन्तं बलाहका अन्नभवन् करालः अक्षोस्थविष्टा मुमुचुः स्तरिद्भिः सनन्तः उच्चैरभिवर्षधारः ततो वैदृशन्तो चतुः समुद्रः समन्ततः ख्यातलोमाग्रसन्त समीरवेगोर्मिभिरुग्रो नक्रो महाभयावर्तो गभीरघोषः अन्तर्बहिश्चाद्भिरतिदुभि खरोई शतो हृदाभिरुपतापितं जगत् चतुर्विधं विक्षो सहात्मना मुनिर्जलम् आप्लुतं क्षां विमनः समत्रशत् तस्यैवम् उद्विक्षतो उर्मिभीषणः प्रभञ्जना घूर्णितो वार्महार्णवः आपूर्जमानो वर्षद्भिरम्बुः खाम् ओपि अध्याद्दीपवर्षाद्रिभिः समं सख्यान्तरिक्षं सदीवं सभागनं त्रैलक्ष्यमासीत् सहो दिगभीराप्लुतं स एको एवोर्वरितो महामुनिर्बभ्राम विक्षिप्पो जटा जडान्धवत् खुत्तीठपरितो मकरैस्तिमिङ्गिलै रूपद्रुतो विचीनवः श्वताहतो तमसि अपारे पतितो भ्रमन् दिशन वेदोक्षं गाञ्च परिश्रमे शीतः क्वचित् मग्नो महावर्ते क्वचित् मग्नो महावर्ते तरलैस्तारितः क्वचित् जदुभिर्भक्षति क्वापि स्वयं अन्यो घातिभिः क्वचिच्छोकं क्वचित् मोहं क्वचित् दुःखं सुखं भयं क्वचित् मृत्युम् अवाप्नोति बाध्यादिभिरुतार्दितः अयुतायुतवर्षाणां सहस्राणि शतानि च व्यतीतयोर्भ्रमतस्तस्मिन् विष्णुमायावृतात्मनः स कदाचित् भ्रमंस्तस्मिन् पृथिव्याः ककुदिः धियः नाग्रोधो पोतं ददृशे फलोपल्लवशोभितं प्रागुत्तरस्वां सखायां तस्यापि ददृशे शिशुं सयानं पर्णपुटके ग्रसन्तं प्रभया तमः महामारकतो श्यामं श्रीमद्वदनपङ्कजं कम्बुग्रीवं महस्करं सुनसं सुन्दरभ्रुवं सास्वैर्जलदकाभातं कम्बुश्रीकर्णोदाडिमं विद्रुमाधरो भाषे स्वशृणायितो सुधास्मितं पद्मगर्भारुणापाङ्ग्यं हृद्दो हासावलोकनं श्वासैर्जलद् बिलसंविघ्नो निम्ननाभिदलोदरं पद्मगर्भारुणापाङ्ग्यं हृद्दो हासावलोकनं श्वासै
सास्वैर्जाद जद बली संग विघ्नो निम्नो नाभि दलोदरम चर्वांगुलिभ्याम पानीभ्याम उन्नीयो चरणं भुजं मुखे निधायो विप्रेन्द्रो धायन्तं विक्षोभिस्मितः तद्दर्शनाद् वीतो परिश्रमो मुदा प्रोत्फुल्लो हृत्पद्मो विलोचनाम्बुजः प्रहिष्टरोमाद् भूतभावसंकितः प्रष्टुं पुरस्तं प्रशसारुबालकं तावत् शिशोर्वै शशिते भार्गवः शान्तशरीरं मशको यथाविशत् तत्रापि अदो न्यस्तमतमचष्टो सकृत्स्नसो यथा पुराम उद पुराम उद उद्दतीव विस्मितः तावत् तावत् शिशोर्वै शशिते न भार्गव भार्गवः शान्तः शरीरं मशको यथाविशत् तत्रापि अदो नास्तम अचष्टो कृष्णसो यथा पुराम उद्दहदतीव विस्मितः खं रदोषी भोग गणान अद्री सागरान दीपानो सवर्षानो ककुबः सुरासुरानो बनाने देशानो सरितः पुरा करानो खेटानो ब्रजोनाश्रमो वर्णवृत्तयोः महान्ति भूतानि अथो भौतिकानि अशो कालंचो नानाजुगकल्पकल्पनं यत्किञ्चित् अन्यद् व्यवहारकारणं ददर्श विश्वं सद् इवावभासितं हिमालयं पुष्पो वहांच तान्नदीं निजाश्रमं यत्रो ऋषि अपश्यतु विश्वं विपश्यन् शशितात् शिशोर वैवहीर निरस्तो नपतात् लयाद्धौ तस्मिन् पृथिव्याः कुकुदी प्रडूढं बटञ्च तत् पर्णपूटे शयानं तोकञ्च तत् प्रेम सुधास्मितेन निरीक्षितो अपांगो निरीक्षणेन अथो तत्बालकं विक्षो नेत्राभ्यां धिष्ठितं हृदि अभयाद् अति संश्लिष्टो परीशक्तमधक्षजं तावत् स भगवान् साक्षाद् जोगाधीशो गुहाशयो अन्तर्दधो ऋषे शब्दो यथे हानिशो निर्मिता त्वम् अनुहथो बटो ब्रह्मन् सलीलं लोकसंप्लवः तिरोधायी खनादस्यो साश्रमे पूर्ववास्थितः इति श्रीमद्भागवती महापुराणे परमहंस संहितायां भय्याः शिक्षां द्वादशस्कन्दे माया दर्शनं नाम नवमोऽध्यायः समाप्तः अथो श्रीमद्भागवती महापुराणे परमहंस संहितायां भय्याः शिक्षां द्वादशस्कन्दे दशमोऽध्यायः प्रारम्भः से सुतोवाच स एवम् अनुभूयेदं नारायणो विनिर्मितं वैभवं मायायास्तमेव शरणं यजौ सुतोवाच स एवम् अनुभूयेदं नारायणो विनिर्मितं वैभवं जोगो मायायास्तमेव शरणं यजौ श्री मार्कण्डेय उवाच प्रपन्न अस्मि अंग्रिमूलं ते प्रपन्नाभयदं हरि जन्माययापि विबुधा मुह्यन्ति ज्ञानोकाशया सुतोवाचो तमेवं निभृतात्मनं वृषेण दिवि पर्यटन् रुद्रान्या भगवान् रुद्रो ददर्शो स्वगणैर्वृतः तथो उमा त्वं ऋषिं वीक्षो गिरीशं समभाषतो पश्येमं भगवान् विप्रं निभृतात्मेन्द्रियाशयं निभृतो उदोज्झसो भ्रातो
बातोपाये यथार्णवः कुर्वस्यो तपसः साक्षात् संसिद्धिं सिद्धिदो भवान्। श्री भगवान वाच नैवेच्छति आशिषः क्वापि ब्रह्मसि मोक्षम् अपि उतो भक्तिं परां भगवति लब्धवानो पुरुषो अव्ययि तथापि संवदिष्यामो भवान्नेतेन साधुना अयम हि परमलाभो नेनाम साधु समागमः। सुतोवाचो इत्युक्त्वा समुपेयायो भगवान् ससतां गतिः ईशानः सर्वो विद्यानां ईश्वरः सर्वदेहिनां तयोरागमनं साक्षाद् ईशयोर् जगदात्मनो न भेदो रुद्धोधि वृत्तिरात्मनं विश्वमेव च भगवांस्तदभिज्ञायो गिरीशो योगमायया अभीषत् तद्गुहाकाशं वायुश्छिद्रो मिवेश्वरः आत्मनि ओपि शिवं प्राप्तं त्वरित पिंगो जटाधरं तार्क्ष्यं तार्क्ष्यं दशभुजं प्रांशु मुद्यन्तमिव भास्करं व्याघ्रो चर्मांबरं शूलो धनु ऋषोऽसि चर्मभि अक्षमालाड्डमरूककपालं परशुंसहो बिभ्राणं सहसाभितम् विचक्षौ हृदि विस्मितः किमिदं कुतो वेति समाधेर्विरतो मुनिः नेत्रे उन्मील्य ददृशे सगणं सोमुपागतं रुद्रं त्रैलोक्यो गुरुं ननाम शिरसा मुनिः तस्मै सपर्यां व्यदधात् सगणायो सोमायो स्वागतान् स्वागतान् पाद्यार्घो धूपोस्रक् धूपोदीपकै तस्मै सपर्यां व्यदधात् सगणायो सोमायो अगेन तस्मै सपर्यां व्यदधात् सगणायो सहो उमाया स्वागतासनो पाद्यार्घो गन्धस्रक् धूपदीपकै आहो त्वात्मानुभावेन पूर्णकामस्यते विभो करवाम किम ईशानो जेनेदं निवृतं निर्वितं जगत् नमः शिवाय शान्ताय सत्त्वाय प्रमीडाय च रजो जुषे अथो घोराय नमस्तुभ्यं तमोजुषे। सुतोवाचो एवं स्तुतः स भगवान् आदिदेवः सतां गतिः परितुष्टः प्रसन्नात्मा प्रहसंस्तम् अभाषत। श्री भगवान् उवाचो वरं वृणुष्व न कामं वरदेशो वयं श्रयोः अमोघं दर्शनं येषां मर्तुः यद्विन्दति अमृतं ब्रह्मणः साधवः शान्ता निःसंज्ञा भूतवत्सलः एकान्तभक्ता अस्मासु नैर्वैरः समदर्शिनः शलोकालोकपालांस्तानो वन्दन्ति अर्चन्ति उपासति अहं च भगवान् ब्रह्मा स्वयं च हरिरीश्वरः न ते मयि उच्यते अजे च भेदम् अनुमपि चक्षते नात्मनश्चो जनस्वापि तद्युष्मान् वयोमिमहि न हि अस्मानि तीर्थानि न देवाश्चेतनोज्जिताः ते पुनन्ति उरुकालेन जुयं दर्शनमात्रतः ब्राह्मणेभ्यो नमस्सामो मे अस्मद्रूपं त्रयीमयं बिभ्रत्वात्मो समाधानत धानो तपः श्राद्धाय संयमय शवनात् दर्शनाद् वापि महापातो कीनयपीव शुद्धेरन् अन्तो याश्चापि किमु सम्भाषणादिभिः। श्रुतोवाचो
इति चंद्रो ललाम अस्यो धर्मो गुह्य बृंहितम बचो अमृतायनम ऋषिर ना त्रिपत कर्णयो पिबन सचीरम मायया विष्णोर भ्रामितः कर्षितो हृशम शिवो भागम मृतोद्धस्तु क्लेशो पुंजहस्तम अवृत श्री मार्कण्डेय वाचो अहो ईश्वरो लीलेयम् दुर्विभाव्या शरीरिणाम् जान्नमन्ति ईशितव्यानि स्तुवन्ति जगदीश्वरः धर्मं ग्राहयितुं प्रायः प्रवक्तारश्च देहिनां चारयन्ति अनुमोदयन्ति क्रियमाणां स्तुवन्ति च नैतावता भगवतः स्वामायामयो वृत्तिभिः न दुष्येतानुभावस्त्वैर्मायिनः कुहकं यथा सृष्टेदं मनसा विश्वम् आत्मनानुप्रविश्यज गुणैः कुर्वद्भिराभाति कर्तेवो स्वप्नो दृग्यथा तस्मै नमः भगवते त्रिगुणायो गुणात्मने केवलाया द्वितीयायो गुरवे ब्रह्ममूर्तये कं वृणेनु परं भुमन् वरं तद्दर्शनात् पूर्णकामः सत्त्वकामः पुमान् भवेत् वरमेकं वृणे अथापि पूर्णात् कामाभिवर्षणात् भगवति अच्युतां भक्तिं तत्परेषु तथा त्वयि श्रुतोवाचो इत्वार्चितो अभीष्टुतश्च मुनिना सुक्तया गिरा तमाहु भगवान् सर्वहो सर्वया चाभिनन्दितः कामो महर्षे सर्वो अयम् भक्तिमान्स्त्वम् अधक्षजे आकल्पान्त्वाद् यशो पूर्णं मजरामरता तथा ज्ञानं त्रैकालिकं ब्रह्मन् विज्ञानञ्च विरक्तिमत् ब्रह्मवर्चस्विनो भूयात् पुराणाचार्यो त्वास्तुते सुतोवाचो एवं वरान् स मुनये दत्तागात्तार्क्षोईश्वरः देवै त्वत्कर्म कथयन् अनुभूतं पुरामुना सोऽपि अवाप्तं महायोगो महिमा भार्गवत्तमः विरचति अधुना ओपि अध्या हरौ एकान्ततां गतः अनुवर्णितमेतत्ते मार्कण्डेयस्य धीमतः अनुभूतं भगवतो मायावैभवम् अद्भुतम् एतद् केचित् विद्यांशो माया संसृतिरात्मनः अनाद्यावर्तितं नृणां कदाचित् कं प्रचक्षते या एवम् एतद् भृगुवर्जो वर्णितं रथाङ्गपानेरनुभावभावितं संस्रावयत् संसृणुवाद् उत उभौ तयोर्न कर्माशयो संस्कृतिर्भवेत् इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयाशिक्षां द्वादश स्कन्धे दशमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयाशिक्षां द्वादश स्कन्धे एकादशोऽध्यायः प्रारम्भः। श्री सौनुकुवाचो अथेमम् अर्थं पृच्छामो भवन्तं बहुवित्तमं समस्तत्तन्त्रो राद्धान्ते भवानो भागवतो तत्त्वविद् तान्त्रिकः परिचर्यायां केवलस्य श्रियः पतिः अङ्गोपाङ्गायुधाकल्पं कल्पयन्ति यथा च जयि तन्नो वर्णयो भद्रं ते क्रियाजोगं बुभुत्सतां
जेनो क्रिया नैपुण्येन मर्तो जयाद अमर्ततां सुतोवाचो नमस्कृत गुरुनो बक्षे विभूतिर वैष्णव वैष्णवीरपि या प्रोक्ता वेद तंत्राभ्याम आचार्यैर पद्मजादिभिः मायाद्वैर नवोभीष्टत्वै सविकारमयो विराटो निर्मितो दृश्यते यत्र सचित्के भुवनत्रयम् एतद्वै पुरुषं रूपं भू पादौ द्वौ शिरो नवः नाभिः सूर्यो अक्षी नासे वायुः कर्णो दिशः प्रभु प्रजापतिः प्रजननं मपानो मृत्युरीशितुः तद्बाहुवो लोकपाला मनश्चन्द्रो भ्रुवौ यमः लज्जोत्तरोधरो लोभाद अन्ताज्योत्स्नास्मयो भ्रमः रोमाने भुरुहा भुम्नो मेघा पुरुषो मूर्धजः जावानयं वै पुरुषो जावत्या संस्थया मितः तावान् असौ अपि महापुरुषो लोकसंस्थया कौस्तुभ्यो व्यापोद्देशेण शात्मो ज्योतिर्विभर्ति अजः तत्प्रभाव्यापिनी साक्षात् श्रीवत्सम् उरसा विभुः स्वमायां वनमालाख्यां नानागुणमयी दधत् वासोच्छन्दोमयं पीतम् ब्रह्मसूत्रं त्रिविधस्वरं विभर्ति स्वाङ्क्षं योगञ्च देवो मकरकुण्डले मौलिं पदं पारमिष्ठं सर्वोलोकाभयङ्करम् अव्याकृतम् अनन्त्याख्यम् आसनं यद् अधिष्ठितः धर्मज्ञानादिभिर्युक्तं सत्यं पद्मो मिहोच्चति वजोः सहो बलोजूतम् मुख्यतत्त्वं गदा दधत् अपान्तत्त्वं दरवरं तेयस्तत्त्वं सुदर्शनं नभो निभं नवहस्तत्त्वम् असिं चर्मो तमोमयं कालरूपं धनुं सारंगं कालरूपं धनुः सारंग्यं तथा कर्मो मयि इषुधिम् इंद्रियाणि शरण्याहुराकुतिरशो स्वनन्दं तन्मात्राणि अशाभिव्यक्तिं मुद्रयार्थो क्रियात्मतां मण्डलं देवजजनं दीक्षा संस्कार आत्मनः परिचर्या भगवतो आत्मनो दुरीतक्षयः भगवान् भगवत्शब्दार्थं लीलाकमलमुद्वहन् धर्मं जसश्च भगवान् श्यामरो व्यजने अवयत् आतोपत्रस्तु वैकुण्ठं दियाधामाकुतो भयं त्रिविध वेदः सुपर्णाख्यो यज्ञं वहति पुरुषम् अनपायिनी भगवती श्री साक्षात् आत्मनो हरे विश्वक्षेण स्तंतमूर्तिर् विदितः पार्षदाधिपः नन्दादयो अष्टौ दास्ताश्च ते अनिमाद्या हरेर्गुणः वासुदेव संकर्षणः प्रद्युम्नः पुरुषः स्वयं अनिरुद्ध इति ब्रह्मन् मूर्तिर्बहु अभिधीयते स विश्वस्तयसो प्राज्ञस्तुरीयो इति स विश्वस्तयसः प्राज्ञः स्तुरीय इति वृत्तिभिः अर्थेन्द्रियाशयो ज्ञानैर्भगवान् परिभावते
अंगोपंगायुधा कल्पैर्भगवान् भगवांस्तच्चतुष्टयम् विभर्ति स्म चतुर्मूर्तिर्भगवान् हरिदीश्वरः द्विजो ऋषभो स एष ब्रह्मयनिः स्वयं दृक् स महिम परिपूर्णो मयाया च स्वयैतत् सृजोति हरति पाति इति आख्यायानावृताक्षो बिभ्रीत इव निरुक्तस्तत्परैरात्मलभ्यो श्रीकृष्ण कृष्णसखो वृषीष्वभानि अगेन श्रीकृष्ण कृष्णसखो वृषीष्वभावनी ध्रुक् राजन्न वंशदहना नपवर्गवीर्यो गोविंद गोपो वनिता ब्रजो भृत्वगीततीर्थस्रव श्रवणमंगल पाहि भित्तान् ज इदं कल्य उत्थायो महापुरुषलक्षणं तच्चित्तः प्रयतो जप्त्या ब्रह्मवेद गुहाशयम् श्रीसौनुकुवाच शुको जदाहो भगवान् विष्णुरातायो शृण्वते सौरागनो मासी मासी नाना बसोति सप्तकः तेषां नामानि कर्माणि अजूतानामधीश्वरै ब्रूहीणः सत्त्वधानानां गुहं सूर्यात्मनो हरे सुतोवाचो अनादि अविद्या विष्णोरात्मनः सर्वदेहिनां निर्मितो लोकतंत्र अयम् लोकेषु परिवर्तते एको एव हि लोकानां सूर्यो आत्मादिकृत हरिः सर्ववेदक्रियामूलं ऋषिभिर्बहुधोदितः कालो देशः क्रियाकर्ता करणं कार्यं मागमः द्रव्यं फलमिति ब्रह्मन् नवोधोक्तो अजयो हरिः मध्वादिषु द्वादशसु भगवान् कालरूपधृक् लोकतंत्रायो चरति पृथक् द्वादशोभिर्गणैः धाता कृतस्थली हेतिर्वासुकी रथोकृत मुने पुलस्तः स्तुम्बूरुरिति मधुमासं नयति अमि अर्जमा पुलः अथौयः प्रहेति पुञ्जीकस्थली नारदः कृच्छनीरश्च नयति एते स्म माधवम् अर्जमा पुलः अथौजः प्रहेति पुञ्जीकस्थली नारदः कृच्छनीरश्च नयति एते स्म माधवम् मित्रोऽत्रिः पौरुषेयो अथो तक्षको मेनकाहयः रथस्वनो इति हियेते शुक्रमासं नयति अमि वसिष्ठो वरुणो रम्भा सहजन्यस्तथा हुः शुक्रश्चित्रोशनश्चैव शुचिमासं नयति अमि इन्द्रो विश्वावसुः श्रोता एलापत्रोस्तथाङ्गिरः प्रम्लोचा राक्षसो वर्यो नभो मासं नयति अमि विवस्वानुग्रसेनस्य व्याघ्रो आसारणो भृगुः अनुम्लोचा शङ्खपालो नभस्साक्षं नयति अमि पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा घृताचि गौतमश्चेति तपोमासं नयति अमि ऋतुर्वर्षा भरद्राजः पजन्नः सेनजित् तथा विश्वो ऐरावतश्चैव तपस्याक्षं नयति अमि अथांशु कश्यपस्तार्ख्यो ऋतसेनस्तथोर्वशी विद्युच्छक्रोर्महासंख्यः सहोमासं नयति अमि भगः स्फुर्योरिष्टनेमिरूर्ण अगेन भगः स्फुर्योरिष्टनेमिरूर्ण आयुश्च पञ्चमः
कर्कोटकः पूर्वचित्तिः पुष्यमासः नयति अमि त्वष्ट्वा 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 ऋचिकतनयो कम्बलश्च तिलोत्तमा ब्रह्मापेतो अथो शतोजित् धृतराष्ट्रो इषम्भरः विष्णुरश्वतरो रम्या सूर्यो वर्चा वर्चाश्च सत्यजित् विश्वामित्रो मखापेतो ऊर्जमासं नयति अमि एता भगवतो विष्णुरादित्यस्य विभूतयोः स्मरतां छन्दयोर्नीणां हरन्ति अंहु दिने दिने द्वादशस्वापि मसेषु देव असौ षडोभिरस्य वै चरन् समन्तात् तनुते परत्रेह च सन्मतिं सामर्गो जजुभिस्तत्लिङ्गैर्ऋषयोः संस्तुवन्ति अमुं गन्धर्वास्तं प्रगायन्ति नेत्वन्ति अप्सरसो अग्रतः उन्नज्यन्ति रथं नागा गामन्यो रथो याजकः चोदयन्ति रथं पृष्ठे नीरिता बलशालिनः बालखिल्यः सहस्राणि षष्टिर्ब्रह्मोर्षयोरमलः पुरतो अभिमुखं जान्ति स्तुवन्ति स्तुतिभिर्विभुम् एवं हि अनादिनिधनो भगवान् हरिरीश्वरः कल्पे कल्पे स्वामात्मानं बुह्य लोको नवति अजो लोका नवति अजोः इति श्रीमद्भागवत महापुराणे परमहंस्याम संहितायां वैयासिक्षां द्वादशस्कन्धे आदित्यो आदित्यबुहो वर्णनं नामैकादशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्षां द्वादशस्कन्धे द्वादशोऽध्यायः प्रारम्भः। श्रीसुत उवाच नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृतो धर्मान् वक्ष्ये सनातनं सनातनान् एतद्वकथितं विप्रा विष्णोश्चरितमद्भुतं महद्भिर्जदहं पृष्ठो नरानां पुरुषोचितम् अत्रो संकीर्तितः साक्षात् सर्वपापो हरो हरिः नारायणो ऋषिकेशो भगवान् सत्त्वतां पतिः यत्रो ब्रह्म परं गुह्यं जगतो प्रभवापयं ज्ञानञ्च तदुप्याख्यानं प्रक्तं विज्ञानसंयुतं भक्तियोगो समाख्यातो वैराग्यञ्च जदाश्रयं पारीक्षितो मुखाख्यानं नारोदाख्यानमेव च प्रायोशोपवेशो प्रायोपवेशो राजर्षेर्विप्रशापात् परीक्षितः शुकश्च ब्रह्मर्षभश्च संवादश्च परीक्षितः योगो धारणयोत्क्रान्तिः संवादो नारदाजयोः अवतारानुगितञ्च सर्गो प्रधानिक अवरतः विदुरोद्धवसंवादः क्षत्रेर्मैत्रेयस्ततः पुराणसंहिताप्रश्नो महापुरुषसंस्थितिः ततो प्राकीतिकः सर्गो सप्तो वैकृतिश्च एगेन् ततो प्राकीतिकः एगेन् ततो प्राकीतिकः सर्गो सप्तो वैकृतिकाश्च जे ततो ब्रह्माण्डो सम्भूतिर्वैराजः पुरुषो यत कालस्य स्थूलो सूक्ष्मस्य गतिः पद्मो समुद्भवः भुवो उद्धरणे अम्बधेर्हिरण्याक्षो वधू यथा ऊर्ध्वतिर्यग् वाक्सर्गो रुद्रो सर्गोस्तथैव च अर्धनारी नरस्याथो यतो सायं भुवो मनुः
सतो रूपा च जास्त्रीनम आद्या प्रकृतिरुत्तमा संत्यानो धर्मपत्नीनां कर्दमश्यो प्रजापति अवतारो भगवतो कपिलस्य महात्मनः देवो हुत्वाश्च संवादः कपिलेन च धीमता नवो ब्रह्म समुत्पत्तिर् दक्षयज्ञो विनाशनं ध्रुवस्य चरितं पश्याद् पृथः प्राचीनवर्हिषः नारदस्य च संवादः ततः प्रयव्रतं द्विजः नाभेस्ततो अनुचरितं ऋषभस्य भरतस्य च दीपो वर्षो समुद्राणां गिरीणां गिरिनदी उपवर्णनं दीपो वर्षो समुद्राणां गिरिनदी उपवर्णनं योतिश्चक्र अगेन दीपो वर्षो समुद्राणां गिरिनदी उपवर्णनं ज्योति ज्योतिश्चक्रस्य संस्थानं पातालो नरक स्थितिः दक्षो जन्म प्रचेतोऽभ्यस्तत् पुत्रीणां संततिः दक्षो जन्म प्रचेतेभ्योस्ततो पुत्रीणां च संततिः यतो देवासुरा जतो देवासुरो नराः स्थिर्यक् नगो खगादयोः त्राष्टस्यो जन्म निधनं पुत्रयश्चोदितेर्दिजः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमक्षणं मन्वन्तरावतारस्य विष्णोर्हयोशिरादयोः कौर्मं मात्स्यं नारोसिंहं वामनञ्चो जगत्पतिः क्षीरोदमथनं त्वद्वदमृतार्थे दिवौकशां देवासुरो महायुध्यं राजो वंशानुकीर्तनम् इक्ष्वाकुजन्मो तद्वंशो शुद्दुन्मश्यो महात्मनः इलोपाख्यानम् अत्रोक्तम् इलोपाख्यानम् अत्रोक्तम् तरोपाख्यानमेव च सूर्यो वंशानुकथनम् शशाद्दा निगादयोः शौकन्नञ्चाथो सर्यातिः ककुत्स्थस्य च धीमतः खट्टाङ्गस्य च मन्धातुः शौभरिः शगुरस्य च रामस्य कुशलन्द्रेश्व चरितं किल्विशापहं निमेरङ्गपरित्यागो जनकानाञ्च सम्भवः रामस्य भार्गवेन्द्रस्य निक्षत्रीकरणं भुवः वैलस्य सोमो वंशस्य जजातेर्नहुषस्य च दोष्मन्तेर्भरतस्यापि शान्तनोस्तत्सुतस्य च जजातेर्ज्येष्ठपुत्रस्य जदोर्वंशो अनुकीर्तितः जत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेव गृहे जन्म ततो वृद्धिश्च गोकुले तस्यो कर्माणि अपाराणि कीर्तानि असुरोद्दिशः पुतानासूपयोपानं शकटोच्चाटनं शिशोः तृणावर्तस्य निष्पेषहस्तथैव बको वत्सयुः अघासुरवधो धात्रा वत्सोपालौ वत्सोपालाबुगुहनं तृणावर्तस्य निष्पेषहस्तथैव बको वत्सयुः अघासुरवधो धात्रा वत्सो पालाबुगुहनं धेनुकस्य सहभातुः प्रलम्बस्य च संक्षयः गोपानाञ्च परित्राणं दावाग्निः परिसर्पतः दमनं कालियस्याहेर्महाहेर्नन्दोमक्षणं व्रतोचर्या तु कन्यानां
तत्रो तुष्टो अच्युतो व्रतई प्रसादो यज्ञपत्नीभ्यो विप्राणञ्चानुतापनं गोवर्धनोद्धारणञ्च शक्रोशुरो सुरभेरथो यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडाचरात्रिषु शंखो चूरस्य दुर्बुद्धेर् वधो अरिष्टस्य केशिनः अक्रूरागमनं पश्यात् प्रस्थानं रामकृष्णयोः ब्रजस्त्रीणां विलापस्य मथुरालोकनं ततः गजो मुष्टिको चानुरो कंसादीनां तथा वदः मृतस्वानयनं सुनः पुनः सन्दीपनिर्गुरः मथुरायां निवसता जदुश्चक्रस्य यत्प्रियं कृतं उद्धवम् आरभ्यां मथुरायां निवसता जदुचक्रस्य यत्प्रियं कृतं उद्धव रामभ्यां जुतेन हरिना द्विजा जरासन्धो समानीत सैन्यस्य बहुशो वधः घातनं जादवेन्द्रस्य कुशस्थल्या निवेशनम् आदानं परिजातस्य सुधर्मः सुरालयात् रुक्मिण्या हरणं युद्धे प्रमत्तो दिशतो हरेः हरस्य जिम्बनं युद्धे बाणस्य भुजकृद्दनं प्राक् ज्योतिषोपतिं हत्वा कन्यानां हरणञ्च यत् चैद्यो पौण्ड्रोको सल्वानां दन्तो वक्रस्य दुर्मतिः शम्बरो द्विविदः पीठो मूरः पञ्चजनादयुः महात्पञ्च वदस्तेषां वाराणस्याश्च दाहनं भरावतरणं भूमेर्निमित्तीकृतो पाण्डवान् विप्रशापापदेशेन संहारः शकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्या हि अखिला प्रक्ता धर्मो विनिर्णयो ततो मर्तो परित्यागो आत्मजोगानुभावतः जुगो लक्षणवृत्तिश्च कलौ नृणाम् उपप्लवः चतुर्विधस्य प्रलयो उत्पत्तिस्त्रिविधात् तथा देहोत्यागस्य राजर्षेर्विष्णुरातश्च धीमतः शखा प्रणयनं ऋषेर्मार्कण्डेयस्य षत्कथा महापुरुषो विन्यासः सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठ यत्पृष्टो अहं मिहास्मीव लीलावतारकर्माणि कीर्तितानिह सर्वतः पतितः स्खलितश्चार्तो खुत्वा वा विवसो गृणन हरये नम इति उच्चैर्मुच्यते सर्वपातुकात् संकीर्तमानो भगवान् अनन्तः श्रुतानुभावो व्यसनं हि पुंसां प्रविश्य चित्तं विधुनोति अशेषं यथा तम अर्को अभ्रमी बाति बातः मृषा गिरस्ता हि असति रसत्कथा न कथति याद् भगवान् अधक्षज तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं तदेव शश्यद मनसो महोत्सवं तदेव सोकार्णवो शोषणं नृणां यदुत्तमः श्लोको जसु अनुगीयते न तद्वचश्चित्रपदं हरिर्जसो जगत्पवित्रं प्रगृणीत कर्हिचित् तद्धाङ्को तीर्थं न तु हंससेवितं यत्राच्युतस्तत्रो हि साधवो अमलः तद्भागविसर्गो जनताग संप्लवो यस्मिन् पतिश्लोकम् अवदत्तमपि नमानि अनन्तस्य जसोऽङ्कितानि जाश्रृणन्ति गायन्ति गृणन्ति साधवः
निष्कर्मम ओपि अच्युत भाववर्जितम नाशवते ज्ञानममलम निरंजनम कुतः पुनः शश्यद् अभद्रमेश्वरे नहि अर्पितं कर्म यदपि अनुत्तमं यशो श्रियामेव परिश्रमः परो वर्णाश्रमाचारो तपः श्रुतादिषु अविश्रुतिः सिद्धारुपादो पद्मयोर्गुणानुवादो शोभनादरादिभिः अविश्रुतिः कृष्णपदारविन्दयोः खिनोति अभद्राणि समं तनोति शतशतस्य शुद्धिं परमात्मभक्तिं ज्ञानञ्च विज्ञानविरागयुक्तं जूयं द्विजाग्रहवत् भूरिभागा शश्याद् आत्मनि अखिलात्मभूतं नारायणं देवदेवं ईशम् अजस्रभावा भजता विवेश अहं च संस्मारितो आत्मतत्त्वं श्रुतं पुरा मे परमर्षि वक्तात् प्रायोपवेशे नृपतिः परीक्षितः सदसि नृषीणां महतां च सिन्नताम् एतद्वः कथितं विप्रः कथनीयो उरु कर्मणः महात्यं वासुदेवस्य सर्वाशुभो विनाशनम् या एतत् श्रावयत् नित्यं जामोक्षण मनन्नधि श्लोकमेकं तदर्धं वा पादं पादार्धमेव वा श्रद्धया वानजो अनुशृणुवात् पुनात्मानमेव स द्वादश्याम् एकादश्यां वा श्रृण्वन् आयुष्वान् भवेत् पठति अनश्नो प्रयतः पूतो भवति पातुकात् पुष्करे मथुरायञ्च दारावत्यां यतात्मवान् उपश्यो संहितामेतां पठितामुच्यते भयात् देवता मुनयोः सिद्धा पितरो मनवो नीपः यच्छन्ति कामान् गृणनः श्रृण्वतो यस्य कीर्तनात् ऋचोषो जजुंसि सामानी द्विजो अधित्वानु विन्दते मधुकुल्या घृतोकुल्यः पयोः कुल्याश्च तत्फलं पुराणो संहिताम् एताम् अधित्तो प्रजतो द्विजः प्रोक्तं भगवता यस्तु तत्पदं परमं व्रजे विप्रो अधित्वाप्नुयात् प्रज्ञान् राजन्न उदधि मे खलां वैश्यो निधु निधिपतीन् त्वञ्च शूद्रो शुद्धेत पातकात् कलिमलो संहति कालनो अखिलेन हरिरितरत्र न गीयते हि अभिक्षणं कलिमलो संहति कालनो अखिलेशो हरिरितरत्र न गीयते हि अभिक्षणं इह तु पुनर्भगवान् अशेषमूर्तिः परिपठितो अनुपदं कथाप्रसङ्गै तदहम् अजमनन्तमात्मतत्त्वं तदहम् अजमनन्तमात्म अजन् एगेन् तदहम् अजमनन्तमात्मतत्त्वं जगदुदयस्थिति संयमात्मशक्तिं दुपरिभिरजो शक्रुशङ्कराद्वैर् दुरोवोषितः स्तवम् अच्युतं नतोऽस्मि त्वमहम् अजम् अनन्तमात्मतत्त्वं जगदुदयस्थिति संयमात्मशक्तिं दुपतिभिरजो शक्रशङ्कराद्वैर्दुरोवशितः स्तवम् अच्युतं नतोऽस्मि उपोचितो उपोचित नवो शक्तिभिः स्व आत्मनि उपचरित स्थिरजङ्गमालयाय उपोचितो नवशक्तिभिः स्व आत्मनि उप
रचितो स्थिरजङ्गो मालयायो भगवतो उपलब्धिमात्रो धाम्ने सुरोरिशभायो नमः सनातनायो स्वसुखो निवृतो चेतहास्तत् बुधस्तान्यभावो अपि अजीनो रुचिरो लीलाकृष्टसारहस्तदीयं व्यातनुतो कृपया यस्तत्तदीपं पुराणं तम अखिलो ब्रजनग्नं व्यासनम नतोस्मि इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादशस्कन्ध्यार्थो निरूपणं नाम द्वादशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां द्वादशस्कन्धे त्रयोदश अध्यायः प्रारम्भः। शिशुतोवाच यं ब्रह्म वरुणेन्दुरुद्रमरुतः स्तुन्वन्ति दिवैष्टवैर्वेदैः साङ्गपादक्रमोपनिषदैर्गायन्ति यं सामगः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्सन्तं न विदुः सुरासुरगणा देवायुतास्मै नमः। पृष्ठे ब्रह्मदमन्दमन्दरगिरिर्गावागुरुकोण्डूयनाथ निद्रालोहो कमठाकृतिर्भगवतः श्वासा नीलः पान्तुव यत्संस्कारकलानुवत्मनो वशाद्बिलानिभेन्नाम्भसाम् यातायातमतन्द्रितं जलदि जलनिधेर्नाद्या विश्रमति पुराणसङ्ख्याशम्भूतिमस्सो वाच्यो प्रयोजने दानं दानशो महात्यं पाठादिश्च निबोधतो ब्राह्म्यं दशो सहस्राणि पद्मं पञ्चोनषष्टि च श्रीवैष्णवं त्रयोविंशश्चतुर्विंशतिशैवकं दाष्टौ श्रीभागवतं नारदं पञ्चविंशति मार्कण्ड्यं नवो वह्निश्च दशो पञ्चोश्चतुःशतं चतुर्दशो भविष्यं स्वात् तथा पञ्चशतानि च दशाष्टौ ब्रह्म वैवर्तं लिङ्गम् एकादशैव तु चतुर्विंशति वराहम् एकाशीतिसहस्रकं स्कान्धं शतं तथा चैकं वामनं दशोकीर्तितं कूर्मं सप्तदशाख्यातं मात्सं तत्तु चतुर्दश एकोनविंशं सौपर्णम् ब्रह्माण्डं द्वादशैव तु एवं पुराणो छन्दोश्चतुर्लक्षो उदाहृतः तत्राष्टादशो सहस्रं श्रीभागवतमिष्यते। इदं भागवता पूर्वं ब्रह्मणेनाभिपङ्कजे स्थितायो भवभितायो कारुण्यात् सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्याख्यानसंयुतं हरिलीलाकथाव्रातामृतानन्दितो सत्सुरं सर्ववेदान्तसारं यद्ब्रह्मात्मकैत्वलक्षणं सर्ववेदान्तसारं यद्ब्रह्मात्मकैत्वलक्षणं यस्तु अद्वितीयं तन्निष्ठं कैवल्यैको प्रयोजनं प्रौष्ठपद्यां पौर्णमास्यां हेमसिंहसमन्वितां ददाति यो भागवतं स याति परमां गतिं। राजन्ते तावत् अन्यानि पुराणानि शताङ्गानि
यावद् भागवतम् नैव श्रूयते अमृतसागरम् सर्ववेदान्त सारम् हि श्रीमद्भागवतमीश्वते तादृशामृततीप्तस्य नान्यत्र साधुरतिः क्वचित् निम्नगानं यथा गङ्गादेवानाम् अच्युतो यथा वैष्णवानां यथा शम्भुः पुराणामिदं तथा क्षेत्राणां चैव सर्वेषां यथा काशी ही अनुत्तमा तथा पुराणो ब्रातानं श्रीमद्भागवतं द्विजः श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंसमेकममलं ज्ञानं परं गीयते तत्रो ज्ञानविरागो भक्तिसहितं नैष्कर्म्यम् आविष्कृतं तच्छिन्ननो सुपटनो विचारणो परो भक्त्या विमुच्यत नरः कस्मै जेनो विभासितो अयम् अतुलो ज्ञानो प्रदीप पुरा तद्रूपेण च नरोदायो मुनः कृष्णायो तद्रूपिणा जोगिन्द्रायो नमस्तस्मै शूकायो ब्रह्मरूपिणे संसार सर्पद्रष्टं जो विष्णुरातम् अमुमुचत् भवे भवे यथा भक्ति पादयोः स्तव जायते तथा कुरुष्व देवेश नाथस्त्वं न यतः प्रभु भवे भवे यथा भक्ति पादयोः स्तव जायते तथा कुरुष्व देवेश नाथस्त्वं न यतः प्रभु नाम संकीर्तनं यस्सो सर्वपापप्रणाशनम् प्रणामो दुःख शमनम् नमामि हरिं परम् इति श्रीमद्भागवत जी महापुराण परमहंस संहितायां वैयासिक्यां द्वादश स्कन्धे त्रयोदश अध्यायः समाप्तः अथो अनेन सह समाप्तमिदं श्रीमद्भागवतम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् असतो मा सद्गमयो तमसो मा ज्योतिर्गमयो मृतोर्मा मृतोर्गमयो रावीरावीर्म एधि वाञ्छकल्पतरुवश्य कृपा सिन्धुभ्यो वच पतितानां पावनभ्यो वैष्णवभ्यो नमो नमः।